सर्वेषां स्वागतं संस्कृत अकाडेमी पक्षतः। अद्य कमला महोदयायाः स्मारक विषये अस्माकं संस्कृत अकाडेमी आन्लैन् द्वारा भाषणकार्यक्रमः आरम्भं क्रियते। प्रथमं शर्मा महोदयः अस्माकं वैदिकमन्त्रं वदति। गणपतिं भवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नस्पृण्वन्नोतिभिः श्रीरसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु शक्तमिव तमुना पुनन्तो यत्र धीरामनसा वाचमक्रता त्रासखाय सख्यानि जानसे भद्रैषां लक्ष्मीर्निहिताधिवाची संज्ञानं विज्ञानं प्रज्ञानं जानदपि जानतु संकल्पमानं प्रकल्पमानम् अपकल्पमानम् अपक्लुप्तं क्लुप्तं श्रेयोपसीय आयत् सम्भूतं भूतं चित्रः केतुप्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानाथभक्तस्तपन्नभितपन्नो रोचनो रोचमानस्सोभनस्सोभमानः कल्याणः स्वस्ति। इदानीं लौकिक प्रार्थना मंजिरा भगिनी करोति। नारायण ते नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो मुरहर भवहर मुकुंद माधव मुरहर भवहर मुकुंद माधव गरुड़ गमन पंकजनाभा मुरहर भवहर मुकुंद माधव गरुड़ गमन पंकजनाभा परम पुरुष भवबंध विमोचन परम पुरुष भवबंध विमोचन नर मृग शरीर नमो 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 नर मृग शरीर नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो जलधि शयन रविचंद्र विलोचन जलरुह भवनुत चरण युगा जलधि शयन रविचंद्र विलोचन जलरुह भवनुत चरण युगा बलिबंधन गोपवधू वल्लभ बलिबंधन गोपवधू वल्लभ नलिनोदर ते नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो आदिदेव सकलागम पूजित आदिदेव सकलागम पूजित यादव कुल मोहन रूपा आदिदेव सकलागम पूजित यादव कुल मोहन रूपा वेदोत्तर श्री वेंकटनायक वेदोत्तर तिरु वेंकटनायक नाथ प्रियते नमो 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 नाथ प्रियते नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो। धन्यवाद।
अस्तु भगिनी, धन्यवादः। इदानीं परिचयं करोति डाक्टर् वरलक्ष्मी भगिनी। स्पीकर् विषये तस्य वरलक्ष्मी भगिनी परिचयं कारयतु। सर्वेभ्यः नमांसि भूयांसि। कमला महोदयायाः स्मृति व्याख्यान कार्यक्रमे व्याख्यातारः सन्ति डॉक्टर भरतभूषण रथ महोदयाः। एते महोदयाः तिरुपतिस्थ नेशनल संस्कृत यूनिवर्सिटी इति संस्थायां साहित्य विभागे असिस्टेंट प्रोफेसर पदभाजः अस्ति। इमे महोदयाः 11 वर्षाणां बोधनानुभवं प्राप्नुवन् षण्णां विद्यावारिधि छात्राणां मार्गदर्शकाः सन्ति। संस्कृत भाषया 4 पुस्तकानि, ओरिया भाषया पुस्तकद्वयं च अमुद्रापयत्। अपि च नित्य समाचार पत्रिकासु सततं लेखान् लिखति। ओडिशा अवार्ड, केंद्रीय साहित्य अकादमी पुरस्कारः, केंद्रीय साहित्य अकादमी युव पुरस्कारः, बाल कविता पाठ पुरस्कारः इत्यादि पुरस्कार भाजः सन्ति। इमे महोदयाः नैके पुरस्काराः अपि प्राप्नुवन् डॉक्टर भरतभूषण रथ वर्याः। अस्माकं सौभाग्येन इमे महाभागाः कमला महोदया स्मृति व्याख्याने अस्मान् उद्बोधयितुम् अत्र उपस्थिताः सन्ति। संस्कृत अकादमी पक्षतः तान् स्वागतीकरोमि। एतैः वचनैः अहं विरमामि। अस्तु भगिनि, साधु। इदानीं महोदयः, अस्माकम् अध्यक्ष महोदयः डैरेक्टर् नीलकण्ठ महोदयः सम्भाषणं करोति। धन्यवादाः। हरिः ओम्। श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादशङ्करं लोकशङ्करम्। सर्वेभ्यः हार्दिकं स्वागतं व्याहरामि। अनेके विद्वद्वराः आचार्यायाः कमला महोदयायाः कुटुम्बसभ्याः कृष्णफणिवर्याः शारदा पद्मावती एवं अनेके जनाः अत्र सम्प्राप्ताः। एवञ्च अनेके पंडिताः जोशुल प्रसादराव महाशयाः एवञ्च अमेरिकातः डॉक्टर वीरय्य महोदयाः अपि अत्र सम्प्राप्ताः। एवं अनेके अस्माकं छात्राः अत्र सम्प्राप्ताः। अद्य कमला महोदयायाः स्मृतिव्याख्यानं श्रोतुम् अत्र आगताः। पुनः एकवारं भवद्भ्यः ज्येष्ठेभ्यः सर्वेभ्यः प्रणमामि। एवञ्च अस्माकं शिष्येभ्यः सर्वेभ्यः आशीर्वचांसि वितरामि। पुनः एकवारं स्वागतं व्याहरामि। आचार्याय अत्र अन्यच्च अस्माकं विद्वन्मित्रं भरतभूषणः तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयात् अस्मान् उद्बोधयितुम् अत्र सम्प्राप्तः। इदानीम् एव अस्माकं वरलक्ष्मी भरतभूषणस्य परिचयं कृतवती।
आचार्यायाः कमला महोदयायाः स्मृतिव्याख्यानम्। अद्य अस्ति आचार्य कमला महोदयायाः स्मृतिदिवसः। प्रायः 15 वर्षेभ्यः पूर्वं 2007 तमे वर्षे जून मासे 8 दिनाङ्के मानस सरोवर यात्रार्थं गत्वा तत्रैव सा महाभागा पुण्यवती दिवम् अगात्। कप्पगन्तुल लक्ष्मणशास्त्री अन्नपूर्णम्मा पुण्यदम्पत्योः प्रियपुत्री इयं महाभागा पितृपादानां लक्ष्मणशास्त्रिवर्याणां प्रोत्साहेन आबाल्यात् एव भाषाणाम् अध्ययने संस्कृत सारस्वत सेवायाञ्च स्व अनुरक्तिं वर्धयामास। संस्कृत तेलुगु भाषाभ्यां सह इयम् अस्माकम् आचार्य प्राकृत भाषायां जर्मन भाषायाञ्च वैदुष्यम् अलभत। जर्मन देशे अस्याः महोदयायाः तत्र जर्मन देशे संस्कृतम् अध्यापयितुम् इयम् आह्वानं प्राप्तवती। किन्तु भारतदेशं विहाय अहं न कुत्रापि गच्छामि, भारतदेशे एव संस्कृतस्य सेवां कर्तुम् इच्छामि इत्युक्त्वा सा तत्र गन्तुं स्व अभीष्टं न तत्र नागच्छामि इति उक्तवती। अध्ययन अध्यापनेषु सर्वकारीय कलाशालायां प्रथित यशस्केन भर्त्रा कोरिडे रघुपतिराय महाशयेन प्रेरिता इयम् एकत्र गार्हस्य धर्मान् सर्वान् अपि शतशः अनुपालयन्ति, अन्यत्र संस्कृतं प्राकृतं च अनवरतम् असेवत इयं महोदया। Life in ancient India as depicted in Prakrit literature इति अमुम् अंशम् अधिकृत्य प्रमाणपुरस्सरं बृहत् ग्रन्थं व्यरचि। इयम् एतस्य ग्रन्थस्य कृते कमला महाभागा प्राकृत ज्ञानभारती पुरस्कारेण सम्मानिता। आचार्य प्रायः संस्कृत अकादम्यां यदा आसीत् तस्मिन् समये 10 ग्रन्थान् संशोध्य मुद्रापितवती अकादमी पक्षतः। एवञ्च कादम्बरी काव्यसुषमा, शान्तिपर्वगत सूक्तयः, वज्जालग्गम् इत्यादि ग्रन्थानां कृते तेलुगु भाषया व्याख्यानं लिखित्वा स्वयं मुद्रापयामास इयं महाभागा। स्वपितृपादैः श्री कप्पगन्तुल लक्ष्मणशास्त्रिवर्यैः लिखितस्य महाभारतस्य तेलुगु अनुवादग्रन्थं संशोध्य इयं महाभागा स्वयं मुद्रापयामास। निजाम कलाशालायां संस्कृत डिप्लोमा किमर्थमित्येत् तस्मिन् समये BA कक्षायां येषां कृते संस्कृतम् अस्ति ते एव MA संस्कृतं कर्तुम् अर्हन्ति इति सर्वकारस्य नियमः कश्चन आसीत्। तत् नियमं मनसि निश्चित्य कमला महाभागा निजाम कलाशालायां संस्कृत डिप्लोमां संस्थाप्य जूनियर एवञ्च सीनियर डिप्लोमां संस्थाप्य सहस्राधिकेभ्यः छात्रेभ्यः संस्कृतम् अध्येतुम् अवकाशं कल्पितवती। एवञ्च
प्राचीने काले विश्वविद्यालयेषु एक्स्टर्नल एग्जामिनेशन्स् इति कश्चन विभागः आसीत्। तस्मिन् विभागे MA अन्याभिः भाषाभिः संस्कृतभाषा आसीत्, किन्तु एक्स्टर्नल एग्जामिनेशन् सिस्टम् यदा सर्वकारेण निर्मूलितम् अस्ति तदा उस्मानिया विश्वविद्यालये दूरविद्याकेन्द्रं स्थापितवन्तः तस्मिन् काले। किन्तु तत्र दूरविद्याकेन्द्रे अन्याभिः भाषाभिः सह संस्कृतस्य कृते अवकाशं न कल्पितवन्तः तदानीन्तनकाल अधिकारिणः। किन्तु इयम् अस्माकम् आचार्या कमला महोदया उस्मानिया विश्वविद्यालयस्य दूरविद्याकेन्द्रे MA संस्कृतं संस्थाप्य प्राक्तनानां कृतभूरिपरिश्रमाणां प्रोफेसर पुल्लेल श्रीरामचंद्रुडु, प्रोफेसर PG लाले, प्रोफेसर मुदिगंटि गोपाल रेड्डी, प्रोफेसर नलिनी साधले इत्यादीनाम् अनेकेषां पंडितानां सहाय्येन पाठ्यप्रणालीं निर्माप्य ग्रन्थानां मुद्रापणे तया कृता परिश्रमा संस्कृतछात्रैः कदापि न विस्मर्यते। किमर्थमिति चेत् इदानीन्तनकालेपि अविच्छिन्नं MA संस्कृतं डिप्लोमा प्रचलति। एवञ्च डिप्लोमा कक्षायाम् उत्तीर्य अनेके जनाः शताधिकाः जनाः प्रतिवर्षं MA संस्कृतम् अध्येतुम् आयान्ति इदानीन्तनकालेपि। तस्मात् कारणात् संस्कृतछात्राः न स्मरन्ति तया कृतप्रयासः। तस्याः महोदयायाः वैशिष्ट्यम् एवं कतिचन वाक्यैः वक्तुं न शक्नुमः वयम्। उस्मानिया विश्वविद्यालय प्राङ्गणे संस्कृत अकादमी अद्यतने राराजते इत्युक्ते केवलं तत्र कारणं हेतुः आचार्य कमला महोदया एव। धनस्य अभावात् सर्वकारस्य प्रान्तीय सर्वकारस्य सहायाभावात् संस्कृत अकादम्याः स्थितिः अतीव गंभीरा दीना च आसीत्। वेतनादिकम् अपि दातुं धनं नासीत्। तस्मिन् समये न निश्चितार्थात् विरमन्ति धीराः इत्युक्तवत् कमला महोदया बहुविधान् क्लेशान् अभिगणय्य तपोनिष्ठया संस्थानस्य तदानीन्तनकाले राष्ट्रीय संस्कृत संस्थानम् इति नवदहल्यां यदस्ति इदानीं सेंट्रल संस्कृत यूनिवर्सिटी इति तत्र नाम परिवर्तितम् अस्ति। तस्मिन् समये अस्माकं कुटुम्बशास्त्रिवर्याः प्रोफेसर कुटुम्बशास्त्रिवर्याः तत्र वैस् चान्सलर् पदव्याम् आसन्। तेषां सहायेन संस्कृत अकादमी कृते पुनर्जीवनं दादयामास इयं कमला महोदया। केवलं कमला महोदयायाः श्रमेण एव इदानीम् अत्र उस्मानिया विश्वविद्यालय प्राङ्गणे संस्कृत अकादमी यथा मया उक्तं पूर्वं चकास्ति इत्यत्र न सन्देहः। इदानीं वयं प्रतिवर्षं प्रायः दशाधिकान् ग्रन्थान् मुद्रापयामः। एवञ्च अनेकेषां छात्राणां कृते संस्कृतस्य प्रचाराय एवं कक्षाः अपि वयं निर्वहन्तः स्मः। तस्मिन् समये यदा संस्कृत अकादम्याः स्थितिः अत्यन्तं दीना आसीत्, कमला महोदया स्वशरीरस्वस्थताम् एवञ्च स्वधनव्ययञ्च अभिगणय्य नवदेहलीं प्रति कियद्वारं वा गतवती इति वयं गणयितुमपि न शक्नुमः। अहमिदानीमपि स्मरामि, प्रोफेसर सुलेमान सिद्दीकी महाशयः उस्मानिया विश्वविद्यालयस्य वैस् चान्सलर् आसीत् तदानीन्तनसमये। Once he shared with me, he on a particular day visited Samskrita Academy suddenly without giving any information to madam.
When he came here to the Sanskrit Academy, she was just taking rest. And Suleiman Siddiqui was telling me that, Neelakantham, I just recently went to Sanskrit Academy, and Professor Kamala Madam just laying down on the floor and taking rest. And I asked her, why madam you are taking such trouble? You can take rest at home. Why are you coming here? Ityukte Kamala Mahabhaganam Vakyani Saha Mahodayah Mam Sravitavan. లేదు లేదు సులేమాన్ సిద్దికి గారు, నేను దీన్ని విడిచిపెట్టను, దీనికి ఏదో ఒక దారి చూపెట్టే కానీ నేను ఇక్కడి నుంచి వెళ్ళను, నేను ఇలా పడుకోనైనా ఉంటాను, దీన్ని ఏమైనా సాధిస్తాను కానీ ఇక్కడి నుంచి వెళ్ళను అనే మాట గుర్తుకొస్తే దుఃఖం వస్తోంది. అంత కష్టపడింది ఆవిడ సంస్కృత అకాడమీ కొరకు. అన్యచ్చ ఆతిథేయేషు అగ్రగణ్య ఆచార్య కమలా మహోదయ. వాళ్ళ ఇంటికి ఎంత చిన్న పిల్లవాడు వెళ్ళినా, ఎంత గొప్ప వ్యక్తి వెళ్ళినా అందరికీ సమానమైనటువంటి గౌరవంతో ఆమె ఇచ్చే ఆతిథ్యం ఎవరూ కూడా మర్చిపోలేని ఆతిథ్యం. ఏవం సంస్కృతే భర్తృహరి వదతి అనుద్ధతాః సత్పురుషాః సమృద్ధిభిః అని. అనుద్ధతాః సత్పురుషాః సమృద్ధిభిః. సత్పురుషాః న కదాచిదపి సమృద్ధిభిః ఐశ్వర్యేణ గర్వం న ప్రాప్నువంతి. తస్య ఏకైకం ఉదాహరణం అస్మాకం ఆచార్య కమలా మహోదయ. ఏవం జూన్ మాసస్య 2007 జూన్ మాసస్య అష్టమే దినాంకే कैलास मानस सरोवरं गत्वा गमनसमये न जानीमः वयम् एवं वदन्ति आसीत् इति अहं श्रुतवान्. इदानीं मानस सरोवरं गच्छामि, पुनः प्रायः आगन्तुं नेच्छामि इति. प्रायः सा ज्ञातवती, तत्रैव गत्वा तस्मादेव प्रदेशात् शिवैक्यं प्राप्नोमि इति सा ज्ञातवती वा न जानीमहे वयं, किन्तु सा तत्र गत्वा तथैव दिवम् अगात् महाभाग. अस्मिन् दिवसे आधुनिक चलच्चित्र प्राक्तन नाटकयोः भरतमुनेः नाट्यशास्त्र दृष्ट्या विवेचनम् इति अमुम् अंशम् अनुसृत्य व्याख्यातुं सिद्धः अस्ति अस्माकं युव विद्वन्मित्रं तिरुपतिस्थ केंद्रीय विश्वविद्यालये नेशनल संस्कृत यूनिवर्सिटी विश्वविद्यालये साहित्य विभागे अध्यापकः डॉक्टर भरतभूषण रथः. अयं युवा विद्वान् संस्कृत साहित्य शास्त्रे कृत भूरि परिश्रमः. ओरिस्सा प्रदेशे एवञ्च सर्वत्र भारते अपि स्वव्याख्यानेन सर्वान् अपि सर्वथा रञ्जयति अयम् अस्माकं युवमित्रम्. तमहम् इदानीम् आह्वये स्वविचारधारां प्रस्तौतुं डॉक्टर भरतभूषण रथ महाशयम्. भरतभूषण आगच्छतु. अस्मान् रञ्जयतु. श्रूयते खलु? श्रूयते. ओम श्री परमात्मने नमः. ओम नीलाचल निवासाय नित्याय परम Unable to hear you, sir. You are on mute. ओके सर. नमो नमः. अधुना श्रूयते? महोदय श्रूयते. आं महोदय. ओम श्री परमात्मने नमः. आचार्याः
के कमला महोदयायाः स्मृतिव्याख्याने वयं समुपस्थिताः। अद्य सुदिनं वर्तते यत् कमला महोदयायाः स्मृतिव्याख्यानमालायां तत्र ये विद्वांसः वर्तन्ते तेषु विद्वद्गणेषु मम उपस्थापनं भवति इति महान् आनन्दः जायते। एतस्मिन् शुभे सन्दर्भे संस्कृतपरिषदः निदेशकाः वर्तन्ते आचार्याः के नीलकण्ठं महाभागाः, अस्माकं गुरवः वर्तन्ते। विशेषतया तिरुपति केन्द्रीय संस्कृत विश्वविद्यालयस्य विविध प्रशासनिक कार्येषु आचार्याणां के नीलकण्ठं महोदयानां योगदानं महत्वपूर्णं वर्तते। अतः अस्मिन् सन्दर्भे तान् अहं सादरं तत्र प्रणामाञ्जलिं निवेदयामि। एवमेव अस्मिन् कार्यक्रमे विशिष्टातिथयः सन्ति श्रीमन्तः केशिराजु कृष्णफणिवर्याः। तेषां विषये अपि मया पूर्वं श्रुतमस्ति, अतः तान् महाभागान् अपि नमोवाक् समर्पयामि। आचार्याः वरलक्ष्मी महाभागाः विविध शिशुसाहित्ये तासां तत्र योगदानं वर्तते, तासां कृते मम प्रणामाञ्जलिम्। एवमेव मित्रमणयः आचार्याः सुब्रह्मण्य महाभागाः ये एतस्य कार्यक्रमस्य सञ्चालकाः आसन्, अतः वर्तन्ते अपि अस्माभिः सह, तान् अपि अहं तत्र प्रणामाञ्जलिं समर्पयामि। अस्मिन् गणे ये समुपस्थिताः सन्ति विद्वांसः सर्वान् अपि तत्र ये विद्वांसः सन्ति तान् सर्वान् अपि, ये च छात्रबान्धवः अत्र उपस्थिताः सन्ति तान् सर्वान् अपि, विशेषतया कमला महोदयायाः परिवारसदस्याः अपि अत्र उपस्थिताः सन्ति इति नीलकण्ठमहोदयाः प्रस्तावितवन्तः। एवं विभूतिस्वरूपा सा वर्तते कमला महोदया, तस्याः विषये श्रुत्वा तत्र अस्मिन् अवसरे ममापि योगदानम् अस्ति इति कथं सम्पर्कः तत्र वर्तते, जनानां सम्पर्कः कथम् अस्ति, सा कुत्र वर्तते, महीयसी सा अस्ति या तावत् नाम शिवस्य तीर्थे कैलासतीर्थे देहं त्यक्तवती, शरीरं त्यक्तवती, सा किं साधारणतया तस्याः गणना कर्तुं शक्यते वा? कदापि न शक्यते। सा तु देवी भवति, सा एव भवानी भवति, सा एव दुर्गा स्वरूपिणी भवति। अतः अहम् उत्कलप्रदेशे अस्मि, सा कुत्र अस्ति, तस्याः व्याख्यानमालायां मम उपस्थापनं, मम योगदानम् एतत्तु अद्भुतं वर्तते। अहं तदर्थं तस्याः कृते मम प्रणामाञ्जलिं समर्पयामि। यद्यपि सा स्वशरीरे अत्र नास्ति अस्माकं मर्त्यमण्डले, सा यत्र कुत्रापि स्वर्गे भवतु नाम, देवी भवतु नाम सा, परन्तु सा अवश्यं मम प्रणामाञ्जलिं स्वीकरिष्यति इति मम विश्वासः, दृढीयान् विश्वासः अयं वर्तते। तर्हि अस्माकं यः विषयः अस्ति आधुनिक चलचित्र तथा प्राक्तन नाटकयोः भरतमुनि नाट्यशास्त्र दृष्ट्या विवेचनम्। अद्य कमला महोदयायाः विशिष्टं व्याख्यानं वर्तते, स्मृति व्याख्यानं वर्तते। सा च महोदया संस्कृतशास्त्राणां सुरक्षायै, संस्कृतशास्त्रस्य प्रचारै प्रसार कथं भवेत् संस्कृतशास्त्राणां, तदर्थं तस्याः योगदानं महत्वपूर्णं वर्तते इति अस्माभिः श्रुतं विदेशकानां मुखात्। अतः संस्कृतशास्त्रं केवलं प्राचीनं शास्त्रमिति न, संस्कृतशास्त्रं प्राचीनम् एवमेव अर्वाचीनम्, अर्थात् साम्प्रतिक समाजे ये विषयाः, ये प्रभावाः अस्माकं समाजे भवन्ति, तेषु प्रभावेषु अपि, तेषु विषयेषु अपि तद् विज्ञानं भवतु, गणितं भवतु, भेषजतत्त्वं भवतु, अथवा तत्र भिन्न भिन्न राजनैतिकं तत्त्वं भवतु, अर्थनीतिः भवतु, एवमेव अस्माकं चलचित्रं भवतु, चलनचित्रेषु अपि संस्कृतशास्त्राणां महत् योगदानं वर्तते इति वयं सर्वे जानीमः। ये पंडिताः अत्र वर्तन्ते, विराजन्ते, विशेषतया अस्माकं निदेशकमहोदयाः, ते तु महान्तः पंडिताः, ते अस्मान् उद्बोधयन्ति मध्ये मध्ये कथं तावत् संस्कृतशास्त्रस्य प्रचारः प्रसारः वैशिष्ट्यं कथं वर्तते इति। अतः एतस्मिन् सन्दर्भे अहम् एकः यः भागः चलचित्रेषु अपि संस्कृतशास्त्रं प्राचीननाटकानां यत् वैशिष्ट्यम् आसीत् तदेव वैशिष्ट्यम् आधुनिक चलचित्रेषु अपि परिलक्ष्यते।
भवतु कुत्रचित् स्खलनं तु अस्ति अवश्यम् आधुनिकशास्त्रेषु आधुनिकचलच्चित्रेषु तत्र स्खलनं तु वर्तते परन्तु सा परम्परा इदानीमपि तत्र अनुवर्तनं भवति सा एव परम्परा इदानीमपि अस्माकं नाट्यजगति अस्माभिः द्रष्टुं शक्यते यदा वयं संस्कृतनाटकानाम् अथवा आधुनिकचलच्चित्राणां विषये किञ्चित् चर्चयामः तदानीम् आचार्य वा यः मुनिः भरतः ऋषिः भरतः तस्य मतम् अवश्यम् अस्माभिः किञ्चित् स्वीकरणीयमस्ति तस्य स्मरणम् अस्माभिः किञ्चित् करणीयमेव वर्तते अपि च नाट्याचार्यः भरतः स एव भवति संस्कृतनाटकानां वा नाटकस्य आद्यप्रवर्तकः इदानीम् एतस्मिन् सन्दर्भे मया एकं तत्त्वं वक्तुं शक्यते तत्र भिन्न भिन्न सम्प्रदायाः भिन्न भिन्न बहूनि शास्त्राणि अस्माकं संस्कृतजगति वर्तन्ते न्यायशास्त्रं वेदान्तशास्त्रम् अथवा द्वैतवेदान्तशास्त्रं धर्मशास्त्रम् अनेके विषयाः सन्ति परन्तु तेषां शास्त्राणां ये आचार्याः वर्तन्ते तेषाम् आचार्याणाम् उद्भवकालः कदा भवति भवतु नाम शङ्कराचार्यः भवतु नाम तत्र मीमांसकः जैमिनी भवतु नाम रामानुजः द्वैतवेदान्तस्य विशिष्टाद्वैतवेदान्तस्य च प्रवर्तकः तेषां सर्वेषामपि पूर्ववर्ती आसीत् आचार्य भरतः यस्य समयः प्रथमशतक इति तत्र विद्वांसः विवदन्ति एतेन ज्ञायते अस्माकम् अलङ्कारशास्त्रं सर्वेषामपि शास्त्राणाम् अपेक्षया बहु पूर्वं तत्र आसीत् अस्माकं जगति अतः एव भरतः यः अलङ्कारशास्त्रस्य यस्तावत् नाट्यशास्त्रस्य आद्यप्रवर्तकः वर्तते सः किमर्थं नाट्यशास्त्रं रचितवान् तस्य कारणं भवति एकदा मनुष्याणां दुःखं दृष्ट्वा इन्द्रादयः देवगणाः ब्रह्मणः समीपं गत्वा निवेदनं कृतवन्तः निवेदनस्य कारणं किम् आसीत् तदेव कारणम् आसीत् यत् दुःखप्रपीडितस्य मानवस्य सद्यः सुखप्राप्तिः कथं भवेत् इदानीं वयं चलचित्रं पश्यामः चलनचित्रं द्रष्टुं गच्छामः कदा गच्छामः कदाचित् सुखसमये गच्छामः कदाचित् दुःखेन यः मानवः वर्तते दुःखी वर्तते सोऽपि किञ्चित् स्वमनः तत्र मनसः शान्तिप्राप्त्यर्थं किञ्चित् दुःखं दूरीकर्तुं सः मानवः गच्छति तत्र चलनचित्रं द्रष्टुम् अतः तदर्थं सः कथयति यत् मनुष्यः यदा दुःखेन भवति तदानीं दुःखप्रपीडितः जनः कथं तस्य वा आनन्दप्राप्तिर्कथं तस्य भवेत् इत्यर्थं देवगणाः सर्वे ब्रह्मणः सविधं गतवन्तः उक्तमस्ति नाट्यशास्त्रे महेन्द्र प्रमुखैः देवैः उक्तः किल पितामहः क्रीडनीयकमिच्छामो दृश्यं श्रव्यं तयद् भवेत् तर्हि दृश्यम् अथवा श्रव्यं किमपि क्रीडनीयकं किञ्चित् तत्र आनन्दकरं तत्त्वं भवद्भिः दातव्यं वर्तते यत् स्वीकृत्य अस्माभिः समाजस्य कृते दातुं शक्यते तदनन्तरं ब्रह्मा देवगणानां वाक्यं श्रुत्वा तत्र भरतस्य नाट्यशास्त्रे वर्तते सर्वशास्त्रार्थ संपन्नं सर्वशिल्पप्रवर्तकं नाट्याख्यं पञ्चमं वेदं सेतिहासं करोम्यहम् इति ब्रह्मणा उक्तम् तदानीं ब्रह्मा उक्तवान् भवतु यदि एवं समस्या तत्र ये समस्यायां पीडिताः वर्तन्ते मानवाः तेषां सुखप्राप्त्यर्थम् अहं पञ्चमं वेदं करोमि यद्यपि चत्वारः वेदाः प्रसिद्धाः सन्ति यद्यपि ऋग् यजुः साम अथर्व इति क्रमेण चत्वारः वेदाः समाजे प्रतिष्ठाः तदानीमपि आसन् परन्तु ब्रह्मा किमुक्तवान् ये तावत् साधारणमनुष्याः ये तावत् सरलमानवाः ये तावत् शास्त्राणि न जानन्ति तेषां कृते अपि अत्यन्तं सरलमेकं तत्त्वम् अस्माभिः दीयते अतः तत्र नाट्यतत्त्वानाम् उपादानस्य संग्रहस्य भरतेन उक्तं वर्तते जग्राह पाठ्यं ऋग्वेदात् सामभ्यो गीतमेव च यजुर्वेदात् अभिनयान् रसान् अथर्वणादपि एवं तत्र यजुर्वेदस्य सकाशात् तावत् पाठानाम् अर्थात् नाट्यपाठानां संग्रहणं सामभ्यो गीतमेव च सामवेदः भवति संगीतवेदः संगीतशास्त्रस्य आरम्भः ततः यजुर्वेदात् अभिनयान् तर्हि यजुर्वेदात् अभिनयविषयकं तत्त्वम् एवम् अथर्ववेदात् सर्वेऽपि रसाः ये वर्तन्ते तेषां रसाणां तत्र समुत्पत्तिः एवं ऋक् यजुः साम अथर्व एवं वेदचतुष्टयस्य साररूपेण यः वेदः तत्र आगच्छति स च वेदः भवति पञ्चमः वेदः नाट्यवेदः इति तर्हि किम् एतेषां प्रयोजनम् अस्य नाट्याख्यं यः तत्र नाट्यतत्त्वं यत्र यस्मिन् वेदे वर्तते तस्य किं प्रयोजनम् इत्यस्मिन् विषये कथयति दुःखार्तानां श्रमार्तानां
शोकार्तानां तपस्विनां विश्रांति जननं काले नाट्यमेतद् भविष्यति। सर्वेषां कृते सर्वेपि जनाः सर्वेपि मानवाः ये दुःखिताः सन्ति, ये दुःखार्तानां श्रमार्तानां ये तावत् श्रमजीविनः सन्ति, ये तावत् शोकार्ताः शोकेन ये सन्ति, दुःखेन ये सन्ति, अपि च तपस्विनां ये तपस्विनः वर्तन्ते, ये तपः आचरणं कुर्वन्ति, तेषां कृते अपि मुनीनां कृते अपि तदर्थं खलु वाल्मीकिः लिखति यत् रामायणं लिखति सः स च तपस्वी वर्तते। तपस्विनां कृते अपि विश्रांति जननं काले नाट्यमेतद् भविष्यति। एतेषां सर्वेषामपि सामाजिकानां विश्रांत समय काले ते किंचित नाट्यं यदि शृण्वन्ति, नाट्यं यदि दृश्यकाव्य माध्यमेन यदि पश्यन्ति, तदानीं तेषां महान् आनन्दः भवति, तेषां दुःखं दूरीभवति। अतः नाटकस्य वैशिष्ट्यं लिखितं तेन न तद् ज्ञानं न तत् शिल्पं न सा विद्या न सा कला नासौ योगे न तत् कर्म नाट्यस्मिन् यद् न दृश्यते। नाट्ये सर्वं वर्तते, सर्वमपि तत्त्वं नाटके परिपूरितं वर्तते। अतः नाटकं दृष्ट्वा जनानां मनोरञ्जनं भवति, जनानां दुःखं दूरीभवति। एतस्य भरतनाट्यशास्त्रस्य कालान्तरे अत्यन्तं तत्र सम्यक् टीकाः अपि वर्तन्ते। विशेषतया आचार्यः धनञ्जयः दशरूपके ग्रन्थे नाट्यतत्त्वम् अत्यन्तं सम्यक्तया प्रतिपादितं वर्तते, तत्र प्रतिपादितम् अस्ति। एवमेव आचार्यः साहित्यदर्पणकारः विश्वनाथः अपि स्वकीय साहित्यदर्पणे 6ठे परिच्छेदे सम्यक्तया नाट्यतत्त्वं तेनापि प्रतिपादितम्। परंतु तत्र लिखति सः अस्माकं दशरूपककारः नाट्यानां किन्तु किञ्चित् प्रगुणरचनया लक्षणं संक्षिपामि। भरतस्य नाट्यशास्त्रं यद् वर्तते तत्तु प्रभूतमस्ति, विशालः ग्रन्थः वर्तते, अनेके भागाः वर्तन्ते। अहं तत्र किं करोमि, लक्षणं संक्षिपामि, अहं किञ्चित् संक्षेपेण तस्य लक्षणं नाट्यतत्त्वम् अहं प्रतिपादयामि। तर्हि किं तावत् नाट्यम् इति कथयति, अवस्थानुकृतिः नाट्यम्, अवस्थानम् अनुकरणं। तत्र श्रीरामः भवतु अथवा भीमः भवतु अथवा अर्जुनः भवतु वा श्रीकृष्णः भवतु, तेषां तत्र महाजनानाम् अवस्थानम् अनुकरणं भवति नाट्यं। न तु केवलं तेषाम्, अपि च अधुना समाजे यत् ये विषयाः तत्र भवन्ति, ये च विषयाः अस्माकं पुरतः दरीदृश्यन्ते, तेषां विषयाणां तत्र अनुकरणं यदि कश्चन नाटके करोति वा रङ्गमञ्चे करोति, तत् नाट्यम् इति कथ्यते। इदानीम् यतः अस्माकं विषयः कंटेम्पररी वर्तते, साम्प्रतिकसमये कथं नाटकस्य अथवा एतस्य तत्त्वस्य तत्र नाट्यतत्त्वस्य आवश्यकता वा प्रयोजनम् अस्ति इति यतः अयं विषयः अस्ति, अतः मध्ये मध्ये अहं किञ्चित् समन्वये करोमि। तत्र भवन्तः चिन्तयन्तु, सर्जिकल स्ट्राइक अस्माकं जातं कदा 2019 तमे संवत्सरे सर्जिकल स्ट्राइक जातं, नाम पाकिस्तान भारत अनयोर्मध्ये कश्चन विवादः आसीत्। ततः ते सन्त्रासवादिनः आगत्य अस्माकं सैनिकान् मारितवन्तः, प्रायः 45 प्रायः एवं सैनिकाः मृताः। अनन्तरम् एकं सर्जिकल स्ट्राइक, तत्र भारतस्य सैनिकानां पक्षतः भारतस्य सैन्य बलं गत्वा पाकिस्तान तत्र नगरे नाम देशे प्रविश्य तत्र सर्जिकल स्ट्राइक कृत्वा आगतवन्तः। अतः तदानीं यत् जातं, याः घटनाः तदानीं सञ्जाताः 2018-19 तमे संवत्सरे, तदुपरि एकं चलचित्रम् आगतं सर्जिकल स्ट्राइक इति नाम्ना। तस्मिन् चलचित्रे सर्वोऽपि विषयः तदानीं यथा विचारः आसीत्, यथा तत्र दुर्घटना आसीत्, यथा प्रधानमन्त्री अथवा अन्ये सर्वे अधिकारिणः यथा चर्चां कृतवन्तः, तेषां चरित्रं सर्वं स्वीकृत्य तस्य अनुकरणम् अन्ये सर्वे नटाः कृतवन्तः चलचित्रेषु। अतः लक्षणं कथं सङ्गच्छति भवन्तः पश्यन्तु। तत् कथयति नाट्यम्। अतः तदानीं या प्रक्रिया आसीत्, या च व्यवस्था आसीत्, तस्याः व्यवस्थायाः तदानीन्तनचित्रस्य अनुकरणम् इदानीं कृत्वा यत् चलनचित्रं निर्मितं वर्तते, तदेव भवति नाट्यम्। दुष्यन्तः अभिज्ञानशाकुन्तलं भवन्तः सर्वे जानन्ति, अथवा पद्मपुराणं पठितवन्तः। महाभारते शकुन्तलायाः यः विषयः आसीत्, कण्वमुनेः यः विषयः आसीत्, स एव विषयः
कालिदासः महाकविः कालिदासः सः अभिज्ञानशाकुन्तलं कृतवान् तत्र किं कृतवान् अवस्थायाम् अवस्थानम् अनुकरणमेव कृतम् अत्र यः दुष्यन्तः इदानीमपि अभिज्ञानशाकुन्तलम् अस्माभिः भिन्न भिन्न कार्यक्रमेषु क्रियते नाटकस्य तत्र रङ्गमञ्चे अस्माभिः उपस्थापनं क्रियते तदानीं किं भवति कश्चन छात्रः साहित्य आचार्य द्वितीयवर्षीयः छात्रः स च दुष्यन्तभूमिकायाम् अवतरणं करोति तदानीं सः दुष्यन्तस्य या अवस्था आसीत् ताम् अवस्थामेव अनुकरोति तदानीं सः आचार्य द्वितीयवर्षीय मदीयः छात्रः न भवति तदानीं सः दुष्यन्तः भवति एवमेव भगवान् श्रीरामः सः रामायणे किं कृतवान् तत्सर्वम् इदानीं कश्चन तत्र नाटके यदि अवतरणं करोति यदि तस्य तत्र नाम चलनचित्रे भवतु अथवा नाटके यदि सः आगत्य नटं करोति तादृशं तर्हि सः श्रीरामः भवति अस्माकं कृते स तु यद्यपि मम पुत्रः भवतु वा मम बान्धवः भवतु अथवा मम कोऽपि परिचितः भवतु वा मम पुत्री भवतु तदानीं मदीयम् इति ज्ञानं न भवति सः श्रीरामः वा सीता इति अस्माकं ज्ञानं भवति एते विषयाः भवन्ति तत्र अभिनयस्य चत्वारः भेदाः वर्तन्ते वाचिकः आङ्गिकः आहार्यः तथा सात्विकाभिनयः एतत् सर्वमपि एते सर्वेपि अभिनयभेदाः इदानीन्तन चलच्चित्रेषु अपि अस्माभिः द्रष्टुं शक्यते वाचिकः नाम वाचा यत् यः अभिनयः भवति वाचिकः आङ्गिकः अंगभंगी माध्यमेन यदि अभिनयः भवति तर्हि आङ्गिकः आहार्याभिनयः वेशः नाम सम्यक् तत्र वस्त्रधारणम् अथवा किमपि भिन्न भिन्न तत्र यदि कश्चन दरिद्रः भवति तादृशं वस्त्रं सः धारणं करोति यदि राजा भवति तथैव वस्त्रं धारणं करोति तर्हि तस्य दर्शनेन एव ज्ञायते सः राजा कश्चन भिक्षुकः कश्चन सन्यासी अतः आहार्याभिनयः एवमेव सात्विकाभिनयः सात्विकाभिनयः भवति तत्र स्तम्भः अथ भवन्तः अहम् एकम् उदाहरणं दातुं शक्नोमि शोले इति एकं चलच्चित्रम् आसीत् शोले अत्यन्तं प्रसिद्धं तत् प्राक्तनं तत्र किं भवति तत्र सात्विकाभिनयः भवति नाम यः ठाकुर साहब इति आसीत् तस्य पुत्री या भवति सा सर्वदा स्तम्भः भवति किमपि न वदति यतः तस्याः पतिः यः आसीत् सः मृतः भवति केनचित् कारणेन तस्मिन् चलच्चित्रे सर्वं वर्तते भवन्तः यदि प्रायः सर्वे दृष्टवन्तः यदि न दृष्टवन्तः तदानीं सः अभिनयः भवति सात्विकाभिनयः एवम् अभिनयभेदः इदानीमपि चलनचित्रेषु अस्माभिः द्रष्टुं शक्यते एवमेव तत्र इदं यत् नाटकं वर्तते अस्य च तत्र नाम भवति रूपकम् इति तस्य नामकरणं विद्वद्भिः कृतमस्ति तत्र रूपकस्य 10 भेदाः वर्तन्ते कथयति नाटकम् अथ प्रकरणं भाणः व्यायोग समवकार डीमाः इहामृग अंकवीथिः प्रहसनम् इति रूपकाणि 10 भेदाः वर्तन्ते तत्र प्रमुखः भेदः भवति रूपकं वा नाटकम् इति अन्ये तत्र 18 उपरूपकाणि अपि वर्तन्ते एवं तत्र नाटकवाङ्मयं नाटकस्य नाट्यतत्त्वम् अत्यन्तं प्रसिद्धम् अत्यन्तं विस्तृतम् अपि अस्ति परन्तु सर्वम् अस्माभिः तत्र इदानीन्तन जनैः न ज्ञायते वयं संस्कृतज्ञः वयं जानीमः परन्तु ये इदानीन्तन समाजे ये चलच्चित्रेषु तत्र अभिनयं कुर्वन्ति ये च निर्देशकाः भवन्ति ते किं जानन्ति वा एतत् सर्वम् अस्माभिः लक्षशः कोटिशः धनं ते सम्पादयन्ति परन्तु तेषां धनसम्पादनस्य मुख्यं यत् तत्र स्रोतः अथवा प्रमुखं स्थलं यत् वर्तते तद् भवति भरतस्य नाट्यशास्त्रं तस्य एव इदानीं किं जातं नाम अड्वान्स् तस्य तत्र अड्वान्स् स्वरूपम् अस्माभिः द्रष्टुं शक्यते इदानीम् अड्वान्स् नाम कुत्रचित् स्खलनमपि अस्ति परन्तु स्खलनविषये भरतः बहुधा वदति एतत् सर्वम् अस्माभिः नाटके न प्रदर्शनीयं तद् अस्माभिः अनन्तरम् आलोच्यते अतः अस्माकं मनसि शङ्का भवति यत् भरतेन यत् नाट्यशास्त्रं कृतं भरतस्य नाट्यशास्त्रे या परंपरा वर्तते यत् तथा यथा दिग्दर्शनम् अस्ति तत् किं केवलं संस्कृतनाटकानां कृते अथवा प्रायोगिकभाषायाम् आञ्चलिकभाषायां यानि नाटकानि सन्ति तेषु नाटकेषु अपि भरतनाट्यशास्त्रस्य कोऽपि प्रभावः अस्ति न वा इति अस्माकं मनसि सन्देहः अस्ति यदि अस्ति तर्हि किं प्रमाणं तदानीम् अस्माकं संस्कृतवाङ्मये ये पण्डिताः सन्ति ते सर्वे पुरतः एव प्रतिभाति अस्ति एव भरतस्य नाट्यशास्त्रमेव इदानीन्तन चलच्चित्रेषु अस्माभिः तदाधारीकृत्य एकमपि अस्माभिः न त्यज्यते सर्वम् अस्ति परन्तु न ज्ञायते अस्माभिः विद्वद्भिः संस्कृतजनैः ज्ञायते पण्डिताः जानन्ति परन्तु छात्राः कदाचित् न जानन्ति अतः मदीयम् अभिभाषणं न तु विद्वांसां कृते अपि च ये नवछात्राः सन्ति ये तावत् नूतनतया संस्कृतक्षेत्रे प्रविष्टाः सन्ति तेषां कृते अथवा ये तावत् विद्वांसः
बहिस्थाः सन्ति संस्कृतेतर विद्वांसः ये सन्ति तेषां कृते मदीयं भाषणं कदाचित् उपयोगाय भवति इति अहं चिन्तयामि। अतः कथं तर्हि वर्तते भरतनाट्यशास्त्रेण सह संस्कृतस्य यत् नाट्यवैभवं तेन सह आधुनिकचलच्चित्राणां कथं तत्र सम्बन्धः अस्ति इति प्रश्नः अवश्यम् आगच्छति। अतः तदानीं तस्य समाधानं भवति। भवन्तः नाटकलक्षणम् एकवारं चिन्तयन्तु। नाटकलक्षणं किं कथयति? नाटकस्य प्रथमं लक्षणं भवति नाटकं ख्यातवृत्तं स्यात् पञ्चसन्धि समन्वितं। तर्हि नाटकं भवति ख्यातवृत्तं। ख्यात नाम प्रख्यात, प्रख्यात इति वृत्तम्। इति वृत्तं नाम प्लाट् अर्थात् मूलविषयः। यं विषयं स्वीकृत्य तत्र उपभागरूपेण एकं नाटकम् अस्माभिः क्रियते। यथा उदाहरणम् इतिहास पुराणादिषु विषयान् तत्र स्वीकृत्य अभिज्ञानशाकुन्तलं महाभारतस्य विषय तत्र विषयाः तत्र उपस्थाप्यन्ते। एवमेव वेणीसंहारं तत्रापि महाभारतस्य विषयः वर्तते। रामायणस्य इतिवृत्तं स्वीकृत्य बालरामायणम्, एवं मध्यमव्यायोगः तत्र महाभारतस्य इतिवृत्तं स्वीकृत्य। तर्हि तेषु तेषु विषयेषु कश्चन भागं कमपि एकं तत्र तत्त्वं स्वीकृत्य नाटकस्य रचना भवति। समयानुगुणं घण्टात्रयं वा घण्टाचतुष्टयं नाटकं भवति। अतः भवन्तः अहं तु चिन्तयामि एतस्मिन् क्षेत्रे अस्माकं तेलुगु चलच्चित्राणां महत्त्वपूर्णा अत्यन्तं समीचीना भूमिका वर्तते। यदि कुत्रचित् अहं तु सगर्वाणि तत्र सगर्वं कथयामि तेलुगु चलच्चित्राणां या भूमिका यच्च वैशिष्ट्यं तथा बॉलीवुड मध्ये हिंदी तत्र जगति अपि तथा वैशिष्ट्यं नास्ति। यतः तेलुगु चलच्चित्रेषु मया अनुभूयते, यतः अहं सम्प्रति तिरुपतौ भवामि, मध्ये मध्ये तद्दर्शनमपि अहं करोमि। तत्र किञ्चित् इदानीं तु किञ्चित् स्खलनं तु सर्वत्र अस्ति, परन्तु ते किञ्चित् परम्परां स्मरन्ति। परम्परां सम्मानं कृत्वा अनन्तरं चलच्चित्रं सर्वं कुर्वन्ति। तादृशः निर्देशकाः तत्र भवन्ति। अतः इदानीं तेलुगु चलच्चित्रं समग्रे भारते प्रसिद्धं। तस्य कारणं भवति तेलुगु एवमेव साउथ बेस्ड चलच्चित्रं सर्वं। तस्य कारणं भवति तत्र किञ्चित् परम्परायाः सम्मानम् अस्ति इति हेतोः। अतः तत्र तेलुगु चलच्चित्रेषु विशेषतया वाल्मीकि रामायणम् आधारीकृत्य तेलुगु भाषया बहूनि चलच्चित्राणि प्राक्तन चलच्चित्राणि वर्तन्ते। सम्पूर्ण रामायणम् इति तत्र सतिराजु लक्ष्मीनारायणः तस्य निर्देशकः बापू इति नाम्ना सह प्रसिद्धः। तस्य तत्र चलनचित्रं वर्तते। तद्भवति किं रामायणम् आधारीकृत्य चलच्चित्रं। 2011 तमे संवत्सरे श्रीरामराज्यम् इति नन्दी पुरस्कारेण अपि तत् पुरस्कृतं वर्तते चलनचित्रं। तदपि रामायणम् आधारीकृत्य। एवमेव भवन्तः पश्यन्तु महाभारतम् आधारीकृत्य बालभारतं, तथैव मायाबजार् इति एकं चलच्चित्रं शशिरेखा परिणयः तत्र महाभारतस्य शशिरेखा परिणयः इति यः प्लाट् भवति इतिवृत्तं तस्मात् एव आनीतम् अस्ति। केबी रेड्डी इति तत्र निदेशकेन तत् चलच्चित्रं निर्मितं वर्तते। अतः एवं तत्र केवलम् अहं तु स्थालीकुलाकन्यायेन किञ्चिदेव उदाहरणत्वेन अहं स्थापयामि। तत्र पद्मपुराणात् भवतु, शिवपुराणात् भवतु, स्कन्दपुराणात्, देवीमाहात्म्यम्, एतेषु बहुषु पुराणेषु तत्र भिन्न भिन्न विषयाः तत्र अस्माभिः स्वीक्रियन्ते। बहुषु पुराणेषु तत्र चलनचित्रं विशेषतया 19th सेञ्चुरी यः संवत्सरः आसीत्, इदानीं जस्ट बिफोर 20 years बिफोर, अधुना अपि तादृशं चलच्चित्रं निर्माणं भवति। परन्तु विशेषतया 1950 तः 2000 तमे संवत्सरे तदभ्यन्तरे यानि चलच्चित्राणि आसन् बहुषु चलच्चित्रेषु पौराणिकम् इतिवृत्तम् आसीत्। अतः अस्माकं तत्र भरतनाट्यशास्त्रेण सह वा नाट्यपरम्परया सह, प्राचीननाट्यपरम्परया सह आधुनिकनाट्यशास्त्रस्य वा चलच्चित्रजगतः कथं सम्पर्कः वर्तते इति एकं प्रमाणम् अस्माभिः प्राप्तं। न तु केवलं पौराणिकं चलच्चित्रम्, अपि च ऐतिहासिकं नाटकमपि। भवन्तः पश्यन्तु मुद्राराक्षसं, मृच्छकटिकं, स्वप्नवासवदत्तं, रत्नावली, एतत् सर्वं वा शिवराजविजयं, वरं कन्या, विवेकानन्द दिव्यजीवनम् आधारीकृत्य बहूनि नाटकानि वर्तन्ते। एवं बहवः तत्र रमणमहर्षेः उपरि अपि नाटकं विरचितं वर्तते। पण्डिचेरी नगरे केनापि विरचितमस्ति। तत्सर्वम् आधारीकृत्य आधुनिकनाट्यकाराः अपि सन्ति। रेवाप्रसाद द्विवेदिनः, राधावल्लभ त्रिपाठी महोदयाः, पुल्लेरु श्रीरामचन्द्र महाभागाः, ते सर्वे महान्तः वर्तन्ते। तेषां नाटकेषु अपि आधुनिकी धारा, ऐतिहासिकं तत्त्वं, भारतस्य इतिहासः, विश्व इतिहासस्य विषये अपि तत्र अस्माकं संस्कृतनाटके भिन्न भिन्न स्तरेषु चर्चा वर्तते। तादृशं चिन्तनं स्वीकृत्य
संस्कृतस्य तादृशम् ऐतिहासिकं चिन्तनं स्वीकृत्य आधुनिक चलचित्रेषु अपि भवन्तः बहुविधं तत्त्वं ज्ञातुं प्रभवन्ति। द मोस्ट दट् इस् अस्माभिः वक्तुं शक्यते यत् हिट् पिक्चर् यत् भवति तत् भवति बाहुबली। बाहुबली किम् अस्ति? माहिष्मति इति राज्यं यदासीत् तस्य एव ऐतिहासिकम् इतिवृत्तं सर्वं तत्र वर्तते। तत् चलचित्रं बहुधनं तेन सम्पादितम् अस्ति, परन्तु ते न जानन्ति। सर्वं ते कुर्वन्ति, परन्तु तेषां कृते एतत् वक्तव्यम् अस्माभिः यत् भवन्तः यत् सर्वं कुर्वन्ति, बहुधनं सम्पादयन्ति, तत् सर्वं भवति संस्कृत आधारितं। तावदेव ते जानन्तु। संस्कृतस्य कृते तेषां किञ्चित् सम्मानं भवतु। अरे अस्माभिः बहु स्वीक्रियते, धनं प्राप्यते, परन्तु तस्य मूलं भवति संस्कृते। एतत् यदि ते जानन्ति तावदेव संस्कृतं किमपि नेच्छति, केवलं सम्मानमेव इच्छति। अतः इदानीं योद्धा अकबर हिंदी चलचित्रं यदि वयं पश्यामः, योद्धा अकबर भवतु, लगान इति एकं चलचित्रं, तत्र ब्रिटिशर्स् कथं शासनं कृतवन्तः ऐतिहासिकं चलचित्रं। तत्र बाजीराव मस्तानी इति राजस्थान गढ़ इति प्रदेशस्य तत्र राजपरम्परायाः देवदास इति यत् चलचित्रं वेस्ट बेंगल इतिहासः तत्र वर्तते। एवं बहूनि चलचित्राणि तत्र ऐतिहासिकं चलचित्रम् अस्माकं पार्श्वे वर्तते। अस्माकम् ओडिशा राज्ये श्री जगन्नाथस्य तत्त्वं स्वीकृत्य स्कन्दपुराणं स्वीकृत्य पौराणिकं चलचित्रं कलिङ्गस्य विजयः, कलिङ्गविजयः। तदानीम् अस्माकं यः राजा आसीत् आन्ध्रप्रदेशस्य विजयनगर राजा, तस्य नाम तस्य इति ऐतिह्यं स्वीकृत्य अपि चलचित्रं वर्तते। एवमेव तत्र चलचित्राणि सर्वाणि अपि पौराणिकम् ऐतिहासिकं च इतिवृत्तं स्वीकृत्य वर्तते। यत् पूर्वमासीत् सा परंपरा इदानीमपि अस्ति इति वयं निश्चप्रचं वक्तुं शक्नुमः। न तु केवलम् ऐतिहासिकं वा पौराणिकम्, अपि च तत्र सामाजिकं तत्त्वं, सामाजिकं वा कविकल्पितं चिन्तनमपि स्वीकृत्य नाटकानि वा चलचित्राणि भवन्ति। अतः साहित्यदर्पणे उक्तमस्ति, इतिहासोद्भवं वृत्तम् अन्यद्वा सज्जनाश्रयम्। सज्जनानाम् आश्रयणं कृत्वा सज्जनानां तत्र दिव्यचरितं स्वीकृत्य अपि सामाजिकं तत्त्वं स्वीकृत्य अपि चलनचित्रम् अस्माभिः कर्तुं शक्यते। तादृशं चलचित्रं तु बहु वर्तते। तत्र तस्य वक्तव्यमेव नास्ति, बहूनि चलचित्राणि तादृशानि सन्ति। इदानीं कोरोना कालः प्रचलति, कोरोनायाः अनन्तरम् अस्माभिः द्रष्टुं शक्यते बहूनि चलचित्राणि आगच्छन्ति। तर्हि सामाजिकं चिन्तनं तत्सर्वं, यतः साहित्यं भवति समाजस्य दर्पणः। अतः यतः समयः 12:00 इति भवद्भिः प्रदत्तः, अतः अहम् इतोपि 5 निमेषेषु समापयामि। तत्र तादृशं चलचित्रमपि तत्र सामाजिकम् इतिवृत्तं स्वीकृत्य समाजे याः घटनाः प्रचलन्ति तासां घटनानां तत्र ग्रहणं कृत्वा अपि सामाजिकं चलचित्रम् अस्माभिः द्रष्टुं शक्यते। अतः ग्रामे ग्रामे नगरे नगरे भिन्न भिन्न पर्वदिनेषु एतत् सर्वं चलचित्रम् अस्माभिः तत्र द्रष्टुं शक्यते। नाटकमपि तादृशं नाटकमपि भिन्न भिन्न समये अस्माभिः समाजे द्रष्टुं शक्यते। सम्प्रति एकं तत्त्वम् आगच्छति, नाट्यबीजं। किं तावत् नाट्यबीजं? नाट्यबीजं भवति मुख्यः विषयः। तर्हि नाटके इदानीं वयं रत्नावली विषये चिन्तयामः। रत्नावली विषये उदयनः तस्य पत्नी वर्तते एका, परन्तु द्वितीया पत्नी या भवति रत्नावली, सा यदि गच्छति तदानीम् उदयनस्य विकासः भवति इति विचारः। तर्हि कथं रत्नावली तत्र गच्छति अन्तःपुरं, कथं पुनः द्वयोः मेलनं भवति? तदानीं नाट्यबीजं यत् सर्वादौ नाट्यबीजं नाटकस्य आरम्भे स्थापनं करोति। द्वीपात् अन्यस्मादपि मध्यादपि जलनिधेः देशोऽप्यन्तात् आनीय झटिति घटयति विधिः अभिमतम् अभिमुखीभूतः। तर्हि विधिः किं करोति? रत्नावलीम् आनीय तत्र समुद्रतटे रत्नावल्याः प्राप्तिर्भवति। सा च रत्नावली यौगन्धरायण व्यापारेण अन्तःपुरं गच्छति। अनन्तरं तत्र तया रत्नावली एवमेव अस्माकम् उदयनः उभयोः सम्पर्कः भवति, विवाहः भवति इति भिन्ना कथा। तर्हि आरम्भः आदौ कथञ्चित् सुन्दरं भवेत्। इदानीं भवन्तः अभिज्ञानशाकुन्तलं पश्यन्तु। स च राजा दुष्यन्तः सः वनं गच्छति, तत्र मृगयार्थं गच्छति। सः आनन्देन वनं गच्छति। वनं गत्वा सः एकं मृगं दृष्ट्वा अन्तः प्रविशति। अन्तः यदा प्रविशति तदानीं मृगस्य तत्र वधं कर्तुं यदा गच्छति ऋषिकुमारकाः आगत्य वदन्ति, अरे आश्रममृगोऽयं न हन्तव्यो न हन्तव्यः। तदनन्तरं सः आश्रमं प्रविशति, शकुन्तलायाः दर्शनं भवति, अनन्तरं नाटकम् अग्रे गच्छति। परन्तु बीजं वा मुखं यद् भवति, यत् प्रमुखं तत्त्वं, प्रथमं तत्त्वं
यत् तत्त्व स्वीकृत्य नाटकस्य आरम्भो भवति तत्तु सुन्दरं भवेत्। अतः तत्र अभिज्ञानशाकुन्तले तवास्मि गीतरागेण हारिणा प्रसभं हुतः एष राजेव दुष्यन्तः सारङ्गेणातिरंहसा इति श्लोकः वर्तते। एवं क्रमेण यथा संस्कृतनाटकेषु परम्परा वर्तते तथैव सा एव परम्परा आधुनिकचलच्चित्रेषु अपि अस्ति। कथम् अस्ति एकम् उदाहरणम् अहं दास्यामि। भवन्तः बहुषु चलच्चित्रेषु एकं पॉइंट एतादृशम् आगच्छति, पिता माता पुत्रः त्रयः मिलित्वा रेलयाने गच्छन्ति, कुत्रापि गच्छन्ति। मार्गे किं भवति, कुत्रचित् रेलस्थानकम् आगच्छति, नाम स्टेशन् आगच्छति। पुत्रः जलं स्वीकर्तुं बटल् स्वीकृत्य प्लाट्फार्म् उपरि गच्छति। सः जलं यदा आनयति तदभ्यन्तरे ट्रेन् गच्छति। किं भवति, पिता माता एकत्र, पुत्रः अन्यत्र। स च पुत्रः अनन्तरं नाटकस्य अन्ते सः अमिताभ बच्चन् भूत्वा सः आगच्छति। अतः नाट्यबीजं कथं भवति पश्यतु। बीजे बीजस्थापनं वा मुखं यत् भवति तत्तु यदि सुन्दरं भवति तर्हि नाटकं तदनुसारमेव नाटकस्य मार्गः भवति। अन्ते नाटकं प्रविशति, मुख प्रतिमुख गर्भ विमर्श निर्वहण प्रवृत्तयः पञ्चसन्धयः अनन्तरं नाटकं सेट् कृत्वा नयन्ति। अतः एतत् सर्वम् इदानीमपि परिलक्ष्यते। भवन्तः किमपि चलनचित्रं पश्यन्तु नाम तत्र मुखं सुन्दरम् अवश्यं भवति। यस्य चलनचित्रस्य मुखं वा बीजं सुन्दरं न भवति तत् चलचित्रं सर्वथा फ्लॉप एव भवति, तस्य सहृदय मनोरञ्जकत्वं तत्र न भवति। अतः मुखं यत् मुखस्य विषये भरतनाट्यशास्त्रे येन तथा उक्तमस्ति तत् सर्वम् अस्माभिः दृष्टम्। पूर्वरङ्गः वा नान्दी कथयति, तत्र यस्मात् रंगे प्रयोगोऽयं पूर्वरंग प्रयुज्यते। पूर्वरंग नाम रंगस्य पूर्वं, नाटकस्य पूर्वं वा चलनचित्रस्य पूर्वं या नान्दी भवति। नान्दी नाम किम्, आशीर्वचन संयुक्ता नित्यं यस्मात् प्रयुज्यते देवद्विज नृपादीनां तस्मात् नान्दी इति संगीता। तर्हि देवद्विज नृपादीनां किञ्चित् अभिवर्णनं, किञ्चित् नमनं भवति, तेषां पूजनं भवति, सा भवति नान्दी। नाटकेषु नान्दी किञ्चित् सम्यक्तया भवति, परन्तु चलनचित्रं भवन्तः पश्यन्तु, किमपि चलनचित्रं भवतु तत्र आरम्भे नाम नाटक पूर्वरंग इत्यत्र किं कथयति सः, रङ्गस्य पूर्वं पूर्वरङ्गः इति। तर्हि नाटकस्य आरम्भे श्रीवेङ्कटेश्वरस्य भवतु अथवा पद्मावत्याः भवतु अथवा साईबाबा इदानीन्तन साईबाबा भवतु अथवा गणेशः भवतु अथवा कापि देवी भवतु, अवश्यं नान्दी भवति। आधुनिकचलनचित्रेषु अवश्यं किञ्चित् तत्र श्लोकपाठनं भवति, अनन्तरं नाटकस्य आरम्भः भवति। तर्हि इमां परम्परां, संस्कृतस्य परम्पराम् आधुनिकचलनचित्रेषु ते सर्वथा ग्रहणं कुर्वन्ति, ज्ञात्वा वा अज्ञात्वा वा तत्तु ते जानन्ति। परन्तु अहं नेशनल स्कूल ऑफ आर्ट्स यत् अस्ति तत्र किम् अस्माकं नाम एक्टिंग विषये अहं पृष्टवान्, तत्र मम मित्राणि सन्ति, ते तु वदन्ति तथा तेषाम् आधुनिकरूपेण किञ्चित् पाठनं भवति, परन्तु शास्त्रीयरूपेण तेषां पाठनम् एतत् सर्वं न भवति इति। परन्तु तत् कार्यम् अस्माकं उत्तरदायित्वं। ते सर्वे अपि जानन्तु एते विषयाः नाटके नाट्यविषयाः सन्ति। एवमेव तत्र एतस्मिन् सन्दर्भे बहु तत्र वक्तव्यम् अस्ति। विशेषतया नायकः कीदृशः भवेत् इति कथयति। अभिगम्य गुणैः युक्तो धीरोदात्तः प्रतापवान् कीर्तिकामो महोत्साहः स्त्रय्या स्त्राता महीपतिः प्रख्यात वंश राजर्षिः दिव्यो वा यत्र नायकः इति दशरूपककारः वदति धनञ्जय। किम् अभिगम्य गुणैः अर्थात आकर्षक गुणयुक्तः। सम्प्रति अहम् एकैकं गुणं वदामि, भवन्तः ये सन्ति तत्र विशेषतया छात्राः ते चिन्तयन्तु। अधुना ये नायकाः भवन्ति सः तत्र अस्माकं प्रभासः भवतु अथवा सः भवतु ऋतिक रोशन भवतु वा सलमान खान भवतु, कोऽपि आकर्षक गुणैः अभिगम्य गुणैः युक्तो नायकः अभिगम्य गुणैः युक्तः भवेत्। अतः यस्य नायकस्य यथा आकर्षकत्वं भवति तदेव चलचित्रं तथा उपरि गच्छति। समानं चलचित्रम् एकः नायकः करोति चेत् 300 करोड़ इन्कम करोति, तदेव चलचित्रं यदि अपरः नायकः करोति 50 करोड़ इन्कम करोति। तर्हि किं कारणम्? आकर्षकगुणैः युक्तः नायकः यदि अस्ति वा नायिका यदि अस्ति तर्हि तत्र समस्या कापि न भवति इति एकः गुणः। एवमेव धीरोदात्तः, स च धीरः भवति, उदात्तः अपि भवति। धीरः साधारणजनानां कृते धीरः
ये उत्तमजनाः तेषां कृते नायकः धीरः भवति, धीरस्वभावः शान्तस्वभावः तस्य भवति। यदि दुर्दान्तः वा क्रिकेट् खलनायकः यः भवति तस्य कृते उदात्तः सः भवति। यथा श्रीरामः रावणस्य कृते उदात्तः, परन्तु वसिष्ठ विश्वामित्र प्रभृतीनां कृते सुग्रीव एतेषां कृते सः धीरः आसीत्। तादृशः नायकः भवेत्, प्रतापवान्, सः प्रतापी भवेत्, सः सर्वथा विजयी भवेत् नायकः। पुनः कीर्तिं, तस्य कीर्तिः सर्वथा भवेत् समग्रे। नाम यः नाटके नायकः भवति सः अवश्यं कीर्तिं प्राप्नोति, तस्य सर्वथा प्रशंसा एव भवति, उत्साही भवति सः सर्वस्मिन् अपि कार्ये सः उत्साही भवति। नायकः यदि कुत्रचित् समस्यायां कोऽपि अस्ति, नायकः स्वपक्षतः गत्वा समाधानं कुर्वन्ति, स एव नायकः भवति। पूर्वतनचलच्चित्रं नाटकं भवतु, इदानीन्तनं चलच्चित्रं वा भवतु। पुनः एकः अपरः विषयः अस्ति, त्रयः त्राता। त्रयी नाम वेदत्रयी, विशेषतया ऋग् यजुः साम, एतेषां त्रयाणामपि वेदानां त्राता अर्थात् रक्षकः भवति नायकः। तर्हि अस्य को अर्थः? तर्हि धर्मो रक्षति, वेदोऽखिल धर्ममूलम् इति अस्माभिः ज्ञायते, वेदः भवति धर्मतत्त्वमेव। तर्हि नायकः सर्वथा धर्मस्य रक्षकः भवति इति कथनस्य अभिप्रायः। तर्हि इदानीन्तनं चलच्चित्रं भवतु वा प्राक्तनं भवतु, यः नायकः भवति सः सर्वथा धर्मरक्षकः एव भवति। भवतु सः किञ्चित् तत्र अन्यस्मिन् मार्गे तस्य अन्यकार्याणि बहूनि भवन्ति, धर्मरक्षकः अस्माकं पुरतः सम्यक्तया न प्रतिभाति, परन्तु धर्मस्य रक्षकं, धर्मस्य सुरक्षा एवमेव ये तत्र दुष्टजनाः तेषां संहारः सः करोति एव। प्रख्यातवंशीयः नायकः भवति, राजर्षिः, कदाचित् राजा अपि नायकः भवति इति प्राक्तनसमये आसीत्। इदानीं तथैव अभिजात्य येषां तत्र गृहस्य येषां नायकाः ये भवन्ति ते तु वित्तशालिनः भवन्ति, तादृशस्य गृहस्य कश्चन नायकः भवति। कदाचित् भवतां मनसि सन्देहः भवति, केषुचित् स्थलेषु दरिद्राः अपि नायकपदं स्वीकुर्वन्ति भवति। नायकस्य लक्षणं तेन दत्तं, लक्षणं नाम सर्वं लक्षणम् आगच्छति इति न, परन्तु मिनिमम 50% लक्षणम् अस्माभिः अवश्यं स्वीकरणीयं। तर्हि चारुदत्तः संस्कृतनाटके अपि दरिद्रनायकः वर्तन्ते। अतः नायकस्य एते गुणाः भवन्ति, एतेषु गुणेषु केचन गुणाः यदि न भवन्ति तथापि नायकत्वं तत्र सिद्ध्यति, तत्र समस्या न भवति। एवं रसः भवति, मुख्यः भवेत् शृङ्गारः वीर एव वा। एकः अङ्गिरसः नाटके भवति वा चलच्चित्रे भवति, सः शृङ्गारः भवतु अथवा वीरः भवतु। अत्र तु वक्तव्यमेव नास्ति, अस्माकं नाटकेषु सम्प्रति शृङ्गारः वीर एव। कुत्रचित् फैटिंग भवति, कुत्रचित् शृङ्गारः भवति। अतः प्रत्येकस्मिन् चलच्चित्रे इदानीं शृङ्गारः वा वीरः अङ्गिरसरूपेण, संस्कृतनाटकेषु कदाचित् अन्यरसाः सन्ति, परन्तु आधुनिकनाटकेषु, आधुनिकचलच्चित्रेषु शृङ्गारः वीर एव वा। अङ्गम् अन्यरसाः सर्वे, अन्ये रसाः सन्ति ते सर्वे अङ्गरसाः भवन्ति। एकम् इतोपि निमेषद्वये समापयामि। किं किं न प्रदर्शनीयम् इति कथयति। दूराह्वानं, बधो युद्धं, राज्यदेशादि विप्लवः, विवाहो भोजनं, शापो उत्सर्गो मृत्युरतं, तथा दन्तच्छेदं, नखच्छेदं, अन्यत् दृढकरं च यत्, शयन अधरपानादि नगरादि अवरोधनं, स्नानानुलेपने च अभिवर्जितो नातिविस्तरः इति कथयति। तर्हि दूराह्वानं, देशविप्लवः, शयनम्, अधरपानं, कामक्रीडाः, एते विषयाः सर्वथा नैव प्रदर्शनीयाः। पुनः किं कथयति, यदि प्रदर्शनम् अपेक्षितं तर्हि न अतिविस्तरः, सामान्यरूपेण प्रदर्शनं भवति। इदानीं देशविप्लवस्य विषये वयं आलोचयामः। वयं नाटके बहूनि नाटकानि, चलच्चित्राणि आगच्छन्ति। देशविप्लवः, जनाः, छात्राः गत्वा स्ट्रैक् कुर्वन्ति, कलाशालायां वा विश्वविद्यालये स्ट्रैक् कुर्वन्ति, तस्य प्रभावः छात्राणाम् उपरि पतति। छात्राः आगत्य स्वविश्वविद्यालये अपि तथैव कुर्वन्ति, अनन्तरं 12 वर्षाणि जेल् गच्छन्ति। को लाभः? अतः सः कथयति एते विषयाः इदानीं समाजः सम्पूर्णतया विभ्रष्टः वर्तते। समाजे किं किं प्रचलति, युवानः किं किं कुर्वन्ति इति अस्माभिः ज्ञातुमपि न शक्यते, चिन्तयितुमपि न शक्यते। तस्य कारणं भवति आधुनिकचलच्चित्राणां स्खलनमेव। तेषां स्खलनप्रभावात् छात्राणां जीवने अपि चरित्रेषु अपि तथा स्खलनम् अस्माभिः अनुभूयते। अतः इमे विषयाः नैव प्रदर्शनीयाः। एवं तत्र अर्थप्रकृतयः, पात्राणां विनियोजनं, भाषाप्रयोगः कथं भवेत्, वृत्तयः कथं प्रयुक्ताः भवन्ति, विच्छङ्गानि कथं भवति, अनेके विषयाः सन्ति। ये सर्वे अपि विषयाः साम्प्रतिकसमाजे अपि, वर्तमानकाले अपि, 21 शतके अपि यानि चलच्चित्राणि अस्माभिः निर्मीयन्ते, न तु केवलम् 21 शतके, भूत भविष्य वर्तमान सर्वत्रापि प्रत्येकस्मिन् समये
संस्कृतशास्त्राणि त्यक्त्वा संस्कृतशास्त्राणां महत्त्वं त्यक्त्वा समाजस्य उद्धारः न भवति। समाजे यत्किमपि भवति तस्य अन्तर्निहिततया तस्य अन्तः कदाचित् आत्मा यथा शरीरस्य अन्तः गुप्तरूपेण वर्तते, शरीरं वा मनः ज्ञातुं न शक्नोति अस्माकं शरीरे आत्मा अस्ति, अस्माकं शरीरे भगवान् स्वयं विराजते इति। तथैव संस्कृतशास्त्राणि समाजे सर्वत्र अत्यन्तम् अन्तर्निहितशक्तिरूपेण वर्तन्ते, तेषां शास्त्राणां सन्मानम् अस्माभिः करणीयम् इति उक्त्वा अस्मिन् कार्यक्रमे मम तत्र भवन्तः माम् आहूतवन्तः इति अहं मम आधमर्यं प्रकटयामि। मम वक्तव्ये कदाचित् दोषाः भवन्ति, अहं तु नूतनतया शास्त्रे भवन्तः सर्वे तु विद्वांसः, अहं तु साधारणः, अतः यदि कुत्रापि दोषः अस्ति तर्हि भवन्तः मम दोषान् तत्र परिमार्जनं कृत्वा माम् उपदिशन्तु। अहं सर्वेषां कृते प्रणामाञ्जलिं समर्प्य विशेषतया निदेशकानां कृते के नीलकण्ठं महोदयानां कृते येषां कारणात् एव अहम् एवमेव कमला माता उभयोर्मध्ये अद्य कश्चन सम्पर्कः वर्तते, विज्ञानस्य सम्पर्कः, विद्यायाः सम्पर्कः, यज्ञस्य सम्पर्कः वर्तते, तदर्थं तेषां नीलकण्ठं महोदयानां कृते मम प्रणामाञ्जलिं विशेषतया समर्पयामि। जयतु भारतं, जयतु संस्कृतं, जयतु श्री वेङ्कटेशः। भरतभूषण धन्यः असि। भवतां संस्कृतधारया वयं सर्वे सम्मोहिताः। भरतमुनेः नाट्यशास्त्रीयलक्षणानि सर्वत्रापि चलचित्रेषु वर्तन्ते, तेषां विषये अस्माभिः विचारः कर्तव्यः इति भवता यः अंशः प्रस्तुतीकृतः तत्र बहु समीचीनं वर्तते भवतां विचारधारा। एवं इदानीम् अत्र प्रायः 30 छात्राः वर्तन्ते, परिशोधकछात्राः वर्तन्ते, ते सर्वेपि अवश्यम् अस्मिन् विषये दृष्टिं प्रसारयन्ति इति अहं विश्वसिमि। धन्यः असि, धन्यः असि। अस्माकम् आह्वानम् अङ्गीकृत्य अत्र आगतः भवान्, अस्मान् उद्दिश्य भाषितवान्, अत्यन्तं मोदे अहं संस्कृत अकादमी च। अत्र इदानीं यद्यपि अनेके किमपि ज्ञातुमिच्छन्ति अनेके जनाः, किन्तु अत्र विशिष्टातिथिवर्याः वर्तन्ते, केशिराजु कृष्णफणिवर्याः वर्तन्ते, एवञ्च कमला महाभागायाः आत्मीयाः सुहृदः अत्र विराजन्ते। अहम् अत्यन्तं सन्तोषं प्राप्नोमि। माणिक्याम्बा महोदया, एवञ्च अस्माकं प्रोफेसर् शशिरेखा महोदया, एवञ्च बहवः विद्वज्जनाः वर्तन्ते। प्रथमं तावत् अहम् अद्यतन विशिष्टातिथिवर्यान् कृष्णफणिवर्यान् अत्र आह्वयामि स्वभाषणेन अस्मान् पावयितुं। कृष्णफणिवर्याः అందరికీ నమస్కారం అండి. తెలుగులో మాట్లాడొచ్చు కదా? శుభ్రంగా. చాలా చక్కటి కార్యక్రమాన్ని మీరు ఆయోజన చేశారు. ఆయన నిజంగానే భరత్ భూషణ్ గారు ఆయన పేరుకి తగ్గట్లుగా భరతముని వారిని ఆవేశించినట్టు, భరతముని యొక్క అంశము కనిపించినట్లు అనిపించింది. వారి సంస్కృత ధార, వారు మాట్లాడినటువంటి విషయాలు, అనేక విషయాలను ఏదైతే సమన్వయపరిచి మనకందరికీ తెలిపారో చాలా చక్కగా ఉంది. సంస్కృత అకాడమీకి విశేషంగా వారు చేస్తున్నటువంటి సేవ, ఈ కార్యక్రమాన్ని ఏర్పాటు చేసి ఇంతమందిని అందరినీ కూడా ఒక చోట రప్పించారు. చాలా సంతోషంగా ఉంది. ఇక్కడ మన ప్రొఫెసర్ కమల గారి అమ్మాయి డాక్టర్ పద్మావతి ఉంది. ఆమె కూడా రెండు మాటలు మాట్లాడాల్సిందిగా నేనే ఆహ్వానిస్తున్నాను. ఎందుకంటే వారి యొక్క సంతానము అంతా అష్టకాల అపర్ణ గారు కూడా ఉన్నారు. తర్వాత కపగంతుల దివాకర్ గారు ఉన్నారు. చాలా మంది ఇక్కడ ఉపస్థితులై ఉన్నారు. చాలా సంతోషం అండి. వారందరి తరఫున కూడా మీకు మరొక్కసారి మా కృతజ్ఞతలు, ధన్యవాదాలు. ధన్యవాదాలు. పద్మజ మాట్లాడుతున్నారా? పద్మావతి బెంగళూరు అస్తి కిలా? బెంగళూరులో ఉన్నారు కదమ్మా, మాట్లాడండి అమ్మా పద్మావతి. నమస్కారం అండి. మొట్టమొదలుగా సంస్కృతం అకాడమీకి, ప్రొఫెసర్ నీలకంఠం గారికి ఈ కార్యక్రమం, బృహత్తర కార్యక్రమం ప్రతి సంవత్సరము మా అమ్మగారి జ్ఞాపకార్థంగా మీరు నిర్వహిస్తున్నందుకు మా కుటుంబం తరఫుగా
తరఫున మేము హృదయపూర్వక కృతజ్ఞతలు చెప్పుకుంటున్నాము. ఇవాళ ప్రొఫెసర్ భరత్ భూషణ్ గారు ఎంతో చక్కగా భరతుడి నాట్య శాస్త్రం గురించి మాట్లాడారు. అందులో చలనచిత్రాన్ని ఉదహరించి మాట్లాడారు. భరతుడి నాట్య శాస్త్రం గురించి అమ్మ కూడా తరచు ప్రస్తావిస్తూ ఉండేవారు అనమాట. ముఖ్యంగా మృచ్ఛకటిక నాటకము లేకపోతే అభిజ్ఞాన శాకుంతల నాటకం నుంచి ప్రస్తావన తీసుకొచ్చి విదూషకుడు ఈ విధంగా ఉంటున్నాడు, ఇది ఈ విధంగా ఉంది అని. మేము టీవీలో సినిమా కార్యక్రమాలు కానీ ఏమైనా కార్యక్రమాలు చూస్తున్నప్పుడు ఇది చూపించకూడదు, ఇది చూపించవచ్చు అని భరతుడు నాట్య శాస్త్రంలో చెప్పాడు. కాబట్టి ఈ విధంగా వాళ్ళు చూపించడం తప్పు, ఇది కరెక్ట్, ఇది ఈ విధంగా ఉండాలి, ఇది ఈ విధంగా ఉండాలని మా అమ్మగారు చెప్పేవారు. ఇవాళ భరత్ భూషణ్ గారి టాక్ వింటుంటే అవన్నీ జ్ఞాపకం వచ్చాయి. చాలా థ్యాంక్స్ ప్రొఫెసర్ భరత్ భూషణ్ గారు, చాలా చక్కగా మాట్లాడారు. అయితే నీలకంఠం గారు ఇందాక ప్రస్తావించినట్టు ఒక ముఖ్యమైన విషయం ప్రస్తావించారు. ఏమన్నంటే మా అమ్మగారు కమలా గారు సంస్కృతాన్ని విదేశాల్లో చిన్న చిన్న పల్లెల్లో గ్రామాల్లో కూడా దాన్ని విస్తరింపజేయాలని నిరంతరం కృషి చేస్తూ ఉండేవారు. దానికి తగ్గట్టుగా సంస్కృతము ఎంఏని సంస్కృతం అకాడమీకి ఎంత కృషి చేశారు నీలకంఠం గారు ఉదహరించారు. దాని ఫండింగ్ కోసం కానీ దాని సంస్కృత దానిలో పుస్తకాలు పబ్లికేషన్ కోసం కానీ అమ్మగారు చాలా కృషి చేసినది అందరికీ తెలుసు. అయితే ఈ సంస్కృతం ఎంఏ గురించి కొన్ని విషయాలు నేను చెప్పాలని అనుకుంటున్నాను. సంస్కృతం ఎంఏ డిస్టెన్స్ లెర్నింగ్ ప్రోగ్రామ్ లో అమ్మగారు ఉస్మానియా యూనివర్సిటీలో ఆ ప్రతిపాదన తీసుకొచ్చినప్పుడు కొంత రెసిస్టెన్స్ అనేది సంభవించింది. ముఖ్యంగా అడ్మినిస్ట్రేషన్ లెవెల్లో ఈ సంస్కృతాన్ని డిస్టెన్స్ లెర్నింగ్ లో ఎవరు చదువుకుంటారు, ఈ విద్యను ఎవరు అభ్యసిస్తారు, దానిలో ఎవరికి ఇంట్రెస్ట్ ఉంది, ఇది ఎందుకు అని చాలా ప్రశ్నలు వచ్చాయి. కానీ అమ్మగారు గట్టిగా సంకల్పించి ఏమన్నారంటే ఒకసారి మొదలుపెట్టి చూద్దాము, తర్వాత అది ఎలా విస్తరిస్తుందో ఎలా అభివృద్ధి చెందుతుందో చూద్దాం, గమనిద్దామని అమ్మగారు అన్నారు. ఆ ప్రకారంగా ఈ సంస్కృత ఎంఏ డిస్టెన్స్ లెర్నింగ్ లో ఇంట్రడ్యూస్ చేస్తే సంవత్సరానికి దాదాపు 1000 మంది విద్యార్థులు ఆంధ్రదేశ్ నలుమూలల నుంచి ఉస్మానియా యూనివర్సిటీలో ఈ ఎంఏ సంస్కృతం చదువుకునేవారు అనమాట. అయితే వీళ్లకు అమ్మగారికి సంవత్సరానికి ఒక నెల వెకేషన్ వచ్చేది, మే నెల మొత్తము కాంటాక్ట్ క్లాసెస్ కి అమ్మగారు వినియోగించేవారు అనమాట. ప్రతిరోజు ఎర్రటెండలో బస్సులో ఉస్మానియా యూనివర్సిటీకి వెళ్ళి వాళ్ళకి కాంటాక్ట్ స్టూడెంట్స్ కి ఎంఏ సంస్కృత్ లెసన్స్ క్యాప్స్యూల్ అంతా 15-20 రోజులు ఆమె చెప్పి వాళ్ళకి సంస్కృతం నేర్పించేటట్టు చేశారు. ఎంఏ లెవెల్, బిఏ లెవెల్లో వీరు అన్నట్టుగా నిజాం కళాశాలలో సంస్కృతం బిఏ డిప్లొమాని పరిచయం చేశారు. దానికి కాను మాడ్యూల్స్ సిలబస్ ఏ విధంగా ఉంటే బాగుంటుంది, ఎందుకంటే ఇది బ్రిడ్జ్ కోర్సు. మౌలికంగా సంస్కృతం తెలిసిన వాళ్ళు కానీ క్లాస్ రూమ్ లో ఇంటర్మీడియట్ బిఏ చదవని వాళ్లకు ఏ విధంగా ఏమేమి అంశాలు పాఠ్యాంశాలు ఉంటే బాగుంటుంది, వ్యాకరణంలో ఏం అంశాలు ఉండాలి, కవిత్వంలో ఏం అంశాలు ఉండాలి, అవన్నీ మౌలికంగా దాన్ని ఏ విధంగా దాన్ని డిజైన్ చేయాలి అని అమ్మ చేసి 3 సంవత్సరాల డిప్లొమాని అమ్మ ఇంట్రడ్యూస్ చేశారు. దానికి తోడుగా ఇంకొక డిప్లొమా కూడా అమ్మ చేసింది, మాకు జ్ఞాపకం ఉంది. కమల గారు ప్రాకృతం డిప్లొమా ఒకటి ఇంట్రడ్యూస్ చేశారు తెలుగు యూనివర్సిటీలో. ఈ డిప్లొమాలో విశేషం ఏంటంటే దివంగతులు కీర్తిశేషులైన తిరుమల రామచంద్ర గారు ప్రాకృతం డిప్లొమా డిజైన్ కి అమ్మగారితో కలిసి తోడ్పాటు చేశారు. ఇద్దరు కలిసి కూడా ప్రాకృతంలో ఒక బ్రిడ్జ్ కోర్సు, ప్రాకృతంలో బిఏ అనేది కొత్తగా పరిచయం చేసి ప్రాకృతం బిఏకి వాళ్ళు పునాది వేశారు. తెలుగు యూనివర్సిటీ ప్రాంగణంలో రోజు సాయంకాలము 5 నుంచి 8 గంటల వరకు క్లాసులు జరిగేవి. మొదటి 2 సంవత్సరాలు కూడా ప్రాకృతం డిప్లొమాకి పాఠాలు చెప్పే వాళ్ళు లేక అమ్మ స్వయంగా వెళ్ళి తెలుగు యూనివర్సిటీ క్యాంపస్ లో ప్రాకృతం బిఏ ని ఇంట్రడ్యూస్ చేసి ఆవిష్కరించి ఆ పాఠాలు అమ్మ స్వయంగా బోధించేవారు. అమ్మ రామచంద్ర గారు కూడా అప్పటికి ఆయన వయసు దాదాపు 80 సంవత్సరాలు పైబడి ఉండేది. అయినా ఇద్దరు కూడా సంకల్పించుకొని ఈ డిప్లొమాని మొదలు పెట్టారు. తర్వాత ఉత్తరోత్తర ప్రాకృతం విద్యను అభ్యసించే విద్యార్థులు ఈ పాఠాలు చెప్పడం జరిగింది. అప్పుడు అమ్మకి కొంత
విరామం దొరికిందనమాట. అంతవరకే అమ్మ ప్రాకృతం డిప్లొమా కూడా చెప్పేవారు. ఇంకొక పని ఏం చేస్తారంటే అమ్మ పల్లె పల్లెలో ఆంధ్ర తెలంగాణ రాష్ట్రాలలో ఉభయ తెలుగు రాష్ట్రాలలో పల్లెటూర్లలో ఈ ఓరియంటల్ కాలేజెస్ ఏ విధంగా నడుస్తున్నాయి, అధ్యాపకులు ఏ విధంగా ఉన్నారు, అక్కడ మౌలిక సదుపాయాలు ఉన్నాయా లేవా, అక్కడ పాఠ్యాంశాలు ఏంటి, ఎలా జరుగుతుంది అని వాళ్ళతోటి చర్చ జరిపేవారు. ఓరియంటల్ కాలేజ్ లెక్చరర్స్ తోటి వాళ్ళు సంతృప్తిగా ఉన్నారా. అంతేగాక ఓరియంటల్ ఎడ్యుకేషన్ అనేది ఆఫ్ బీట్ ఎడ్యుకేషన్, మెయిన్ స్ట్రీమ్ కాకుండా ఉండేది. వీళ్ళకు కూడా మెయిన్ స్ట్రీమ్ తో సమానంగా BA MA ఏ విధంగా అయితే మెయిన్ స్ట్రీమ్ లో ఉందో వాళ్ళతో సమానంగా గుర్తింపు రావాలి అనేది మా అమ్మగారి ఉద్దేశం ఉండేది. దానికి గాను ఓరియంటల్ విద్యార్థులకు ఇంటికి పిలిచి ట్రైనింగ్ ఇచ్చేవారు. పరీక్ష ఎట్లా రాయాలి, సంస్కృతం MA ఎంట్రన్స్ ఎట్లా రాయాలి, సంస్కృతం BA పరీక్ష ఎట్లా రాయాలి. ఓరియంటల్ స్ట్రీమ్ లో 12 ఏళ్ళు విద్యార్థులు చదువుకొని వచ్చాక వాళ్ళకి పరీక్ష ఎలా రాయాలనే తెలియదు. సంస్కృత జ్ఞానం అయితే ఉంటుంది అనమాట. అయితే రామశబ్దము రాయండి అంటే అకారాంత పుల్లింగో రామశబ్ద అని రాసి మిగతాది వదిలేయటము, లేదా ఇదేంటి జ్ఞాన శబ్దం రాయండి అంటే జ్ఞానం జ్ఞానే జ్ఞానాన్ని శేషం పుంవత్తు, ఈ విధంగా వాళ్ళు వదిలేశారు. వీళ్ళకి మార్కులు ఎలా ఇవ్వాలి నేను అని అమ్మ చాలా తాపత్రయపడి ఓరియంటల్ స్ట్రీమ్ లో చదువుకున్న విద్యార్థులు కూడా మన కాలేజ్ యూనివర్సిటీ స్ట్రీమ్ లో చదువుకునే BA MA విద్యార్థులతో సమానంగా వాళ్ళ గుర్తింపు ఉండాలి, వాళ్ళకి సమానంగా ట్రైనింగ్ ఇవ్వాలని మా అమ్మగారు ఎంతో పడేవారు. అటువంటి విద్యార్థులు కనుక అమ్మకు తారసపడితే పరీక్ష ఎలా రాయాలి, ఎలా ఎగ్జామ్ లో మార్కులు ఎట్లా వచ్చేటట్టు చేయాలని మా అమ్మగారు చేసేవారు. ఇంకొకటి ఏంటంటే ఆఫ్ బీట్ ఎడ్యుకేషన్ లో వేదిక పాఠశాలలు ఉండే, వైదిక విద్య నేర్పించడానికి ఉండే వేద పాఠశాలలకి అమ్మ ఊరు సంచరించి ఆ వేద పాఠశాలని విజిట్ చేసేవారు అనమాట. శ్రీశైలంలో, తిరుపతిలో, మైసూరులో పాఠశాల సందర్శించి అక్కడ అధ్యాపకులతో మాట్లాడి వాళ్ళ వేద పాఠశాలలో ఏ విధంగా ఉంటుంది, వాళ్ళ విద్యా బోధన విధానము ఏమేం, వాళ్ళ సిలబస్ ఏంటి అవన్నీ కనుక్కొని వాళ్ళకి ఫండింగ్ ఉందా ఇవన్నీ చేసి చేతనైనంత సాయం, చేతిలో ఒక 1000 రూపాయలు ఉంటే 1000 రూపాయలు వాళ్ళకి అప్పటికప్పుడు డొనేట్ చేసి చేయటం నేను నా కళ్ళతో చూశాను. తిరుపతి, బనారస్, శ్రీశైలం, మైసూరు 4 ఊళ్ళల్లో వేద పాఠశాలలకు అమ్మ విజిట్ చేసి వాళ్ళకు సపోర్ట్ చేయటం అనేది నేను చూసిన విషయం అన్నమాట. తర్వాత BA లెవెల్లో తెలుగు నిజాం కాలేజ్ లో తెలుగు, సంస్కృతము లేదా హిస్టరీ ఈ విధంగా 3 సబ్జెక్ట్స్ తో కలిసిన BA ఉండేది. అందులో ప్రతిభను ప్రదర్శించే విద్యార్థులకు MA సంస్కృతం చదువుకోమని, MA తెలుగు కానీ వేరే సబ్జెక్ట్స్ కంటే కూడా ఎందుకు సంస్కృతం చదవాలి, సంస్కృత విద్యను అభ్యసించాలంటే 2 కారణాలు చెప్పేవాళ్ళు. సంస్కృతంలో తగినంత రీసెర్చ్ ఇంకా జరగలేదు, సంస్కృతంలో పరిశోధన చేయాల్సిన అంశాలు చాలా ఉన్నాయి, దానికి మీలాంటి బ్రైట్ విద్యార్థులు కావాలి. ఇంకో సంస్కృత భాషలో చాలా అణిముత్యాలు కాకుండా అని మా అమ్మగారు వాళ్ళని ప్రోత్సహించేవారు. తర్వాత మహాభారతం విషయానికి వస్తే ఇంకా నెక్స్ట్ ఫేజ్ మహాభారతం విషయానికి వస్తే మహాభారతం ఫండింగ్ కి కూడా మా అమ్మగారు ఎంతో కృషి చేశారు. మొదటి ఫేజ్ ఆఫ్ ఫండింగ్ కుటుంబం నుంచి నగదు లభ్యీకృతమైంది. కానీ రెండో ఫేజ్ అరణ్య పర్వం నుంచి మొదలు పెడితే ఆర్ష విజ్ఞాన ట్రస్ట్ వారు ఈ మహాభారతానికి ఫండింగ్ చేశారనే అనేది అందరికి విదితమే. కాకపోతే ఆర్ష విజ్ఞాన ట్రస్ట్ నుంచి ఈ ఫండింగ్ అనేది ఫెసిలిటేట్ చేసింది మా అమ్మగారే జస్టిస్ కోదండ రామయ్య గారిని కలిసి వారి ద్వారా ఈ ఫండింగ్ ఏర్పాటు చేసి మహాభారతాన్ని వెలుగులోకి తీసుకొచ్చారు. ఎడిటింగే కాకుండా వెనక ఉండే నగదు సహాయం కూడా అందేటట్టు మా అమ్మగారు చేశారు. కాబట్టి ఆమెది ఎప్పుడు సదా నిరంతరం అంటే సంస్కృత పల్లెల్లో దేశ విదేశాలలో విస్తరించాలి. సంస్కృతం ఈజ్ అ డెడ్ లాంగ్వేజ్ అంటారు, డెడ్ లాంగ్వేజ్ కాదు, అది ఎప్పటికీ జీవించి ఉన్న భాష. ఆ భాషను ఎంతమంది అభ్యసిస్తే అంతకాలం సంస్కృతం జీవించి ఉంటుంది, జీవించాలి అని ఆమె కోరిక.
ఈ అవకాశం ఇచ్చిన ప్రొఫెసర్ నీలకంఠం గారికి సదా కృతజ్ఞతతో నేను నమస్సుమాంజనలు సమర్పించి సెలవు. ధన్యవాదాలమ్మా పద్మావతి. చాలా సంతోషం. అమ్మ గురించి చెప్పుకోవడానికి ఇంకా చాలా విషయాలు ఉన్నాయి. ఎందుకంటే సుమారుగా 35 సంవత్సరాలు 40 సంవత్సరాలు ఆమెతో పాటు తిరిగాను నేను మా శశిరేఖ మేడం మేమందరూ కూడా. చాలా చెప్పుకోవాల్సినవి ఉన్నాయి. ఈ మధ్యలోనే నిర్మల గురించి విన్నాను. మన ఈ సంభాషణ ఉంది అని చెప్పడం కోసం ఫోన్ చేస్తే ఈ దుర్వార్త విన్నాను. చాలా బాధ కలిగింది. సో అమ్మగారి గురించి చెప్పుకోవడానికి అనేక విషయాలు ఉన్నాయి. కాకపోతే ఇది ఆన్లైన్ లో కాబట్టి మనకి సమయం సరిపోదు. చాలా చక్కటి అనేక విషయాలు గుర్తు చేశామా, మీకు ధన్యవాదాలు. ఇప్పుడు ఇక్కడ ప్రొఫెసర్ శశిరేఖ గారు ఉన్నారు. మేడం శశిరేఖ గారు, శశిరేఖ మేడం ఒక 2 నిమిషాలు. శశిరేఖ గారు మేడం చెప్పండి. నమస్కారం మహానుభావ. సర్వేభ్యः అభినందనాంజలి తావత్ వితీర్యతే. ఆంధ్ర భాషామాశ్రిత్య వా సంస్కృత భాషామాశ్రిత్య వా యథేచ్ఛం వా భరతేన భూషణత్వేన భరతనాట్య శాస్త్ర విషయాः प्रतिपादिताः, अतीव समीचीनतया प्रतिपादिताः. प्रथमं तावत् विषयस्य विषये चयनमेव अद्भुतम् अस्ति. तदेव उत्तमं नाटकं मन्येऽहम्. यतोहि एतत् सर्वं दृश्यकाव्यमेव. तत्र अस्माभिः सर्वैरपि अभिनय एव क्रियते. आङ्गिकं वाचिकम् आहार्यं विना सात्विक त्रिविध अभिनयोपेतम् अस्माभिः तत्र उपन्यासः प्रस्तूयते. अतः समीचीनतया कृतं. यतोहि तत्र अलङ्कारशास्त्रज्ञाः, अत एव अन्यच्च समकालीनत्वम् अत्र अस्ति. साम्प्रतिकं रिलेवेण्ट् इति उच्यते किल, तदा यथा तत्र अतीव तत्र स्वल्पसमये एव विस्तृतः अंशः प्रस्तुतः. अतः भवन्तः अस्माकं तत्र हार्दिकम् अभिनन्दनम् अर्हन्ति. थैंक यू मैम, थैंक यू, धन्यवादः. एवमेव नीलकण्ठ महाभागस्तु सर्वदा तत्र वेरी एक्टिव् वर्तते, अतीव एक्टिव् वर्तते. कार्यक्रमाः सर्वथा प्रचाल्यन्ते एव. अतः तेभ्यः अभिनन्दनानि वितीर्यन्ते. एवमेव उक्त्वा प्रत्येकस्मिन् समारोहे मया किञ्चिदेव तत्र सम्भाषणं दीयते एव. अत एव अस्मिन् समारोहे एतदेव पर्याप्तम् इति मन्येऽहं विरमामि. ధన్యవాదాలు మేడం. మీ ధైర్యమే ముందుకు నడిపిస్తోంది మమ్మల్ని. నడవాలి చాలా బాగుంది, సమీచీనంగా ఉంది. అండ్ అలసిపోకుండా. ఓకే. అహం పునః కదాచిత్ విస్మరామి ఏకం అంశం ప్రస్తౌతుమిచ్చామి. ఏవమేవ జూన్ 14 అస్య మాసస్య 14 दिनाङ्के अस्माकं गुरुवर्याणां आचार्य पुल्लल श्रीरामचन्द्रुडु पादानां स्मृति दिवसः वर्तते. तस्मिन् दिवसे अस्मान् उद्दिश्य प्रबोधयितुं प्रोफेसर विरूपाक्ष जेट्टीपाल डायरेक्टर सांदीपनी वेदविद्या प्रतिष्ठानम् उज्जयिनी मध्य प्रदेशतः कांट्रिब्यूशन ऑफ पुल्लल श्रीरामचन्द्रुडु टू अलंकार शास्त्र इत्यमुम् अंशम् उद्दिश्य अस्मान् बोधयितुम् आगच्छन्ति. तस्मिन् सन्दर्भेपि भवतां सर्वेषां कृते सादरं स्वागतं व्याहरामि. कृपया तत्रापि आगच्छन्तु. विरूपाक्ष जेट्टीपाल महाशयाः संस्कृते कृत भूरि परिश्रमाः, तेषां व्याख्यानं वर्तते जून 14. ఇప్పుడు మాణిక్యాంబ మేడం, ప్రొఫెసర్ మాణిక్యాంబ మేడం వచ్చారు. చాలా సంతోషం మేడం. కమలా మేడం కి అత్యంత ఆత్మీయులు మీరు. మీరు ఒక 2 నిమిషాలు మాట్లాడాలి. ఆహ్వయామి భవతీం మాణిక్యాంబ మేడం. నీలకంఠం గారు నమస్కారం మేడం. మీరు చాలా మంచి కార్యక్రమాన్ని పెట్టారు.
కమలా మేడం గారి పరిచయం మీకు నాకు ఇంచుమించుగా ఒకసారి. మీకు స్టూడెంట్ అయి ఉండొచ్చు కానీ నిజాం కాలేజీలో మిమ్మల్ని మొదటిసారి చూశాను నేను. కమలా మేడం గారితో కూడా నిజాం కాలేజీలోనే పరిచయం. నేను నిజాం కాలేజీలో వెళ్ళడం నాకు ఎంత అదృష్టకరం నేను ఎప్పుడు అనుకుంటా. నా జీవితంలో మొదటిసారి నిజాం కాలేజీలో ఉద్యోగం చేయడం అన్నది నా అదృష్టంగా భావిస్తాను. ఎందుకంటే ఒక వ్యక్తిగా, ఒక ఆచార్యులుగా, ఒక విద్యార్థుల్ని ప్రోత్సహించే వ్యక్తిగా ఎలా ఎదగాలో నేను అక్కడ నేర్చుకున్నాను. కమలా మేడం గారు, జీనత్ సాగ్దా గారు, ఈ ఇద్దరు స్త్రీలు ఔన్నత్యాన్ని ఎలా సంపాదించగలరు, దాని మార్గం ఏమిటి? దాని మార్గం ఒకటే, నిశ్చలమైన మనసుతోటి నిరంతరం పనిచేయడం తప్పితే ఇంకొకటి ఏమీ లేదని వాళ్ళిద్దరి ద్వారా తెలుసుకున్నాను. అక్కడ నాకు వచ్చిన సంస్కృత జ్ఞానాన్ని చూసి కమలా మేడం నన్ను ఎంఏ చేయడానికి ప్రోత్సహించారు. అప్పుడు నేను భయపడ్డాను. లేదమ్మా నువ్వు ఎడం చేత్తో అన్నారు. ఎడం చేత్తో రాశాను, కుడి చేత్తో రాశాను, కానీ చాలా దీక్షతో 2 సంవత్సరాలు ఉద్యోగం చేస్తూ కుటుంబం సంపాదించుకుంటూ నేను ఎలా చదివానంటే కమలా మేడం వల్లే చదివాను. వాళ్ళ ఇంటికి ఎప్పుడు వెళ్ళినా సమయం అన్నది లేదు. అక్కడ ఎప్పుడైనా వెళ్ళొచ్చు, ఎప్పుడైనా పాఠం చెప్తారు. అలాగా కమలా మేడం నాకు గురువు గారు, ఒక ఆదర్శప్రాయమైన ఐడల్ అంటారు చూడండి, రోల్ మోడల్. అలాగా ఆవిడని చూశాను. ఆవిడ పిల్లలందరినీ కూడా బాగా తెలుసు. ఆడపిల్లలు ఎంత చక్కగా, ఎంత సంస్కృతితోటి, సభ్యతతోటి ఎదిగారో మీరందరూ చూస్తున్నారు. వాళ్ళందరూ చిన్నతనంలో చూశాను నేను. నీలకంఠ కూడా ఆయన కుమారుడు అనేటువంటి అనేవారు. ఆవిడ అలాగా చూసుకున్నారు. ఈయన కూడా అంత గౌరవం ఇచ్చారు. అది 2 వైపులా ఉండాలి కదా, అది 2 వైపులా అవసరం. అది తర్వాత ఇంకొక విషయం ఏమిటంటే ఆవిడ సంస్కృత అకాడమీ గురించి పడిన వర్షం ఎంత శ్రమ పడ్డారు, ఎంత బాధపడ్డారు, ఎంత శ్రమించారంటే ఒక సమయంలో నేను అన్నాను, ఎందుకు మేడం మీరు ఇంత శ్రమ పడుతున్నారు, ఇది ఒకళ్ళ శ్రమతో అవుతుందా, మీరు ఇంత శ్రమ పడకండి అని కూడా చెప్పాను. ఎందుకంటే నాకు ఆవిడ అవసరం కాబట్టి, ఆవిడ గురించి అవసరం ఆలోచించేదాన్ని కాబట్టి. అట్లా అనకూడదు మాణిక్యాంబ. ఒకళ్ళైనా ప్రయత్నం మొదలు పెడితే అవుతాయి. తర్వాత సద్గురు శివానందమూర్తి గారి భారం పంపడంతో ఆయన విరాళం ఇవ్వడం, అక్కడి నుంచి దానికి మంచి ఇది తీసుకొచ్చి ఆవిడ లక్ష్యం సిద్ధి పొందింది. తర్వాత చాలాసార్లు నేను సంస్కృత అకాడమీకి వెళ్ళిందని ఆవిడ ఉన్నప్పుడు. తప్పకుండా ఎందుకో మరి చిత్రం, ఒక అరటిపండు నాకుండేది, ఒక ఇడ్లీ నాకుండేది, ఒక ఇది నేను వస్తాను ఆవిడకి తెలియదు. కానీ అంత ప్రేమ, అంత ఆప్యాయత, అంత మేమిద్దరం మళ్ళీ సమానమైన ఉద్యోగంలో ఉన్నట్టే ఉండి ఆ అన్యోన్యత, ఆ ప్రేమ, ఆవిడ ఆదర్శాల ప్రకారం నేను నడవగలిగితే చాలా అదృష్టం అని నేను అనుకుంటాను. ప్రయత్నం చేశాను. తర్వాత ఏంటంటే పద్మ చెప్పింది, పద్మావతి చెప్పిందంతా, పద్మ చిన్నపిల్ల దగ్గరుండి ఆవిడ శ్రమంతా చూస్తాను. అంతకుముందు రఘుపతిరావు గారు ఉన్నప్పుడు నేను చూశాను. అదొక సంసారం, అదొక హాయిగా జరిగిపోతుండేది. తర్వాత ఎన్ని సమస్యలు, తర్వాత సమస్యలతో పాటు ఈ అకాడమిక్ దీన్ని కూడా ఏమాత్రం వదలకుండా ఆవిడ పడిన శ్రమ, ఆ పద్మను చూసింది నేను కూడా చూశాను. ఆ పద్మ చాలా చక్కగా చెప్పింది. పద్మావతి చెప్పినవన్నీ చూస్తుంటే ఆ చిన్నపిల్ల చాలా కోల్పోయింది. వాళ్ళ అమ్మగారి దగ్గర ఉండడానికి ఇంట్లో ఉండేవారు కాదు. ఆ చిన్నపిల్లకి ఉండాల్సిన అంత ఉండేది కాదు. అక్క చెల్లెలు కూడా ఉండేవారు కాదు. కానీ ఏమిటంటే ఆ లక్ష్యం, ఆ తల్లి యొక్క వ్యక్తిత్వాన్ని బట్టి ఆ పిల్లలు కూడా అలాగే ఎదిగారు. ఆ అమ్మాయి కూడా చాలా వృద్ధిలోకి వచ్చింది. నాకు నీలకంఠం గారు నాకు ఈ అవకాశాన్ని ఇచ్చినందుకు చాలా సంతోషంతో అశ్రుపూరిత శ్రద్ధాంజలి ఘటిస్తున్నాను కమలా మేడంకి. నమస్కారం. ధన్యవాదాలు మేడం. మీరు రావడం చాలా ఆనందం వేసింది. చాలా
जोशी वर्तते वा? जोशी संतोष कुमारः संतोष महोदय अस्ति महोदय। अस्मि अस्मि श्रूयते वा सर्? सर धन्यवादः। आचार्य कमला महोदयायाः स्मृतिव्याख्यान कार्यक्रमे अस्मिन् उपस्थितेभ्यः सर्वेभ्यः विद्वद्भ्यः सादरं प्रणामाः। इदानीं राष्ट्रीयस्तरे एवं अन्ताराष्ट्रीयस्तरे केषुचन स्थलेषु न्यायशास्त्रं, व्याकरणशास्त्रम् एवं पदवाक्यप्रमाणशास्त्राणि इतरत्र ज्योतिष इत्यादि विभागाः तेषां शास्त्राणाम् अध्ययनं प्रचलति। एवमेव संस्कृतवाङ्मये अनेकानि शास्त्राणि सन्ति। कृषिशास्त्रम् एवं पाकशास्त्रम् एवं वास्तुशास्त्रं शिल्पशास्त्रम् इत्येवम् इत्यादीनि शास्त्राणि बहूनि सन्ति। एवमेव नाट्यशास्त्रमपि शास्त्रमेव। नाट्यशास्त्रस्य अध्ययनमपि इदानीम् आधुनिककाले बहवः विषयाः परिवर्तिताः पाठ्यप्रणाल्याम्। इदानीं थियेटर् आर्ट्स् रूपेण कोर्स् वर्तते, MA कोर्स् इत्यादिकं वर्तते विश्वविद्यालयेषु सर्वत्र। तथैव नाट्यशास्त्रस्य अध्ययनमपि एतानि शास्त्राणि अस्माकं नाम महाविद्यालयस्तरे विश्वविद्यालयस्तरे ऐच्छिकरूपेण विषयरूपेण भवन्ति चेत् तर्हि वरमिति मे अभिप्रायः। अद्यतन कार्यक्रमे अस्मिन् अस्माकं संस्कृत अकाडेम्याः निमन्त्रणं पुररीकृत्य अङ्गीकृतवन्तः डॉक्टर भरतभूषण महोदयाः एतावत्पर्यन्तं तत्र नाट्यशास्त्र आधुनिकचलचित्र प्राक्तननाट्यशास्त्रयोः भरतमुनिनाट्यशास्त्रदृष्ट्या विवेचनम् इत्यंशम् उररीकृत्य एतावत्पर्यन्तं तत्र सम्यक् उद्बोधितवन्तः। नाट्यशास्त्रीयलक्षणानि एवं चतुर्विध अभिनयाः इत्यादि विषयाः तत्र प्रस्तावितानि। एवमेव रामायण महाभारत कथाधारितानि विरचितानि नाटकानि एवं पौराणिकम् ऐतिह्यम् आधारीकृत्य निर्मितानि चलचित्राणि इत्यादि विषयाः बहवः तत्र अल्पे एव काले बहवः विषयाः तैः प्रस्तुताः। तेभ्यः संस्कृत अकाडेमी पक्षतः सभापक्षतः मत्पक्षतश्च धन्यवादान् वितरामि। महोदयाः धन्यवादाः। एवं अद्यतन विशिष्टातिथि महोदयाः कमला मैडम महोदयायाः परिवारजनः कृष्णपनिवर्याः एतेभ्यः अपि सभापक्षतः संस्कृत अकाडेमी पक्षतः अहं कृतज्ञताञ्जलिं समर्पयामि। एवमेव कमला मैडम महोदयायाः पुत्रिका तत्र पद्मावती ताभ्यः महोदयाभ्यः अपि धन्यवादान् वितरामि। एवमेव अद्यतन कार्यक्रम अध्यक्षाणाम् अस्माकं संस्कृत अकाडेमी निदेशकानां आचार्य के नीलकण्ठ महोदयानामपि सभापक्षतः अहं धन्यवादान् वितरामि। एवमेव अस्मिन् कार्यक्रमे बहवः विद्वांसः बहवः तत्र उपस्थिताः सन्ति। एवं आचार्य पी शशिरेखा महोदयाभ्यः एवं आचार्य माणिक्याम्ब महोदयाभ्यः एवं कमला मैडम महोदयायाः परिवार सदस्यानां सर्वेषाम् अहं धन्यवादान् समर्पयामि। एवमेव उपस्थितानां सर्वेषां विद्वत् जनानां अहं सभापक्षतः धन्यवादान् वितरामि। अनन्तरं सूचना एवं आगामिनि जून मासस्य 14 दिनाङ्के एवमेव पुनः वयं मिलामः। इदानीं समयः अतीतः भवति इति कृत्वा पुनः एकवारं संस्कृत अकादेमी पक्षतः अस्माकम् आचार्यायाः कमला महोदयायाः परिवार सदस्यानां सर्वेषां कृते एवमेव ये छात्राः अस्माकम् अत्र सर्वे उपस्थिताः तेभ्यः एवञ्च विद्वद्भ्यः सर्वेभ्यः प्रणामाञ्जलिं वितरन् वयं शान्तिमन्त्रेण समापयामः।
हरिः ओम श्री गुरुभ्यो नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्ति। शुभमस्तु।